ओम श्री परमात्मने नमः। अथैकोनविंशोऽध्यायः। राजोवाच। व्रतं पुंसवनं ब्रह्मन् भवता यदुदीरितं तस्य वेदितुमिच्छामि येन विष्णुः प्रसीदति। श्रीशुकुवाच। शुक्ले मार्गशिरे पक्षे यो सिद्धभर्तरनुज्ञया आरभेत व्रतमिदं सर्वकामिकमादितः। निशम्य मरुतां जन्म ब्राह्मणान् अनुमन्त्र्य च स्नात्वा शुक्लदति शुक्ले वसितालङ्कृताम्बरे पूजयेत् प्रातराशात् प्राग्भगवन्तं श्रिया सह। अलं ते निरपेक्षाय पूर्णकाम नमोऽस्तु ते। महाभूपतिपते नमः सकलसिद्धये यथा त्वं कृपया भूत्वा तेजसा महिनौजसा जुष्टैः गुणैः सर्वैस्ततोऽसि भगवान् प्रभु विष्णुपत्नी महामाये महापुरुषलक्षणे प्रियेथा मे भगवतो लोकम् आलोकमार्त नमोऽस्तु ते। ओम नमो भगवते महापुरुषाय महानुभावाय महाविभूतिपतये सा महाविभूतिर्बलिम् उपहराणीति अनेन हर हर मंत्रेण विष्णुरावाहन अर्घपाद्योपस्पर्शन स्नान वासुपवीत विभूषण गंध पुष्प धूप दीपोपहाराद्युपचार हंस समाहित उपाहरेत। हवि विशेषम तु जुहुयादनले द्वादशाहुतिः। ओम नमो भगवते महापुरुषाय महाभूपतिपते स्वाहेति। श्रियं विष्णुं च वरदा वासिसां प्रभवावुः भक्त्या सम्पूजयेन्नित्यं यदीच्छेत सर्वसम्पदा। प्रणमे दण्डवद्भूमौ भक्तिप्रहरेण चेतसा दशवारं जपेन मन्त्रं तथा स्तोत्रमुदीरयेत्। युवां तु विश्वस्य विभु जगतः कारणं परम् इयं हि प्रकृतिः सूक्ष्मा माया शक्तिर्दुरत्यया। तस्याधीश्वरा साक्षात् त्वमेव पुरुषः परा। त्वं सर्वयज्ञैज्ञेयं क्रियेयं फलभुग्भवान् गुणव्यक्तिर्यं देवी व्यञ्जको गुणभुग्भवान्। त्वयि सर्वशरीरात्मा श्रीशरीरेन्द्रियायशया नाम रूपे भगवती प्रत्ययस्त्वमपाश्रया यथा युवां त्रिलोकस्य वरदौ परमेष्ठिनौ तथा मा उत्तमश्लोक सन्तु सत्या महाशिषा इत्यभीष्टूय वरदं श्रीनिवासं श्रिया सह। तन्निसार्योपहरणं दत्त्वा च मनमर्चयेत् तथा स्तुवीत स्तोत्रेण भक्तिप्रहेण चेतसा यज्ञोच्छिष्टमवघ्राय पुनरभ्यर्चयेद्धरिं पतिं च परया भक्त्या महापुरुषचेतसा प्रियस्तैस्तैरुपनमेत प्रेमशीला स्वयं पतिः। बिभ्रयात् सर्वकर्माणि पत्न्या उच्चावचानि च कृतमेकतरेणापि दम्पत्योरुभयोरपि पत्न्या कुर्यादनर्हायां पतिरेतत्समाहितः। विष्णोर्व्रतमिदं विहन्यात् कथञ्चन विप्रान् स्त्रियो वीरवती स्रग्गन्धबलिमण्डनैः अर्चेदहरभक्त्या देवनियमम् आस्थितः। उद्वासुदेवं स्वेधाम्नि तन्निवेदितमग्रतः अद्यादात्मविशुद्ध्यर्थं सर्वकामर्थे तथा। एतेन पूजाविधिनामासान् द्वादशहायन्नीत्वाथोपचरेत् साध्वी कार्तिके चरमे हनि सोभूपेऽपस्पृश्य कृष्णमभ्यर्च्य पूर्ववत् पयाश्रितेन जुह्यायाचरुणा सहस्रपिशा। पाकयज्ञविधानेन द्वादश एवाहुतिः पतिः
आशीषा शिरसादाय तुजय प्रीतैः समीरिता प्रणम्य शिरसा भक्त्या भुञ्जीत तदनुज्ञया आचार्यम् अग्रतः कृत्वा वाग्यता सा बन्धुभिः दत्यात्पत्ने चरौ शेषं सुव्रजत्वं सुसौभगम् एतच्चरित्वा विधिवदृतं विभोरभिस्मितार्थं लभते पुमानि स्त्रीत्वेथास्थाय लभते सौभगं श्रियं प्रजां जीवपति यशो गृहम् कन्या च विन्देत समग्रलक्षणं वरं तु वीराहति किल्बिषा गतिं वृतप्रजा जीवसुता धनेश्वरी सुदुर्भगा सुभगा रूपमग्रं विन्देद्विरूपा विरुजा विमुच्यते आमयाभिनिन्द्रकल्पदेहम् एतत्पठन्नभ्युदे च कर्मण्यन्यन्ततृप्तिः पितृदेवतानां दुष्टा प्रयच्छन्ति समस्तकामान् होमावसाने हुतभुगः श्रीहरिश्च राजन्महन्मरुतां जन्म पुण्यं दितिर्व्रतं चाभिहितं महत्ते इति श्रीमद्भागवते महापुराणे वैशाखिक्यमष्टादशसहस्रायां पारमहंस्यां संहितायां षष्ठस्कन्धे पुंसमनव्रतकथनं नाम एकोनविंशोऽध्यायः। बोले वृंदावन बिहारी लाल जी की जय। इति षष्ठस्कन्धः। हरि ओम तत्सत्। ओम नमो भगवते वासुदेवाय। श्रीमद्भागवत महापुराणं सप्तमस्कन्धः। अथ प्रथमोऽध्यायः। राजोवाच समः प्रिया सुहृद्ब्रह्मन् भूतानां भगवान् स्वयम् इन्द्रियस्यार्थे कथं दैत्यान्नवधीद्विषमो यथा नाहस्यार्थः सुरगणैः साक्षान्नि श्रेयसात्मना नैवासुरेभ्यः विद्यसे नोद्वेगस्यागुणस्य हि इति न सुमहाभागनारायणगुणान् प्रति संशया सुमहान् जातस्तद्भवान् क्षेतुमर्हति। श्रीशुकुवाच साधु पृष्ठं महाराज हरेश्चरितम् अद्भुतं यद्भागवतं महात्म्यं भगवद्भक्तिवर्धनं गीयते परमं पुण्यं ऋषिर्नारदादिभिः नत्वा कृष्णाय मुने कथिष्ये हरेः कथां निर्गुणोऽपि अजोऽपि व्यक्तो भगवान् प्रकृतेः परः समाया गुणमाविश्य बाध्यबाधकतां गता सत्त्वं रजस्तम इति प्रकृतिर्नात्मनो गुणाः न तेषां युगपद्राजन्यासमुल्लास एव च जयकाले तु सत्त्वस्य देवर्षीन् रजसो असुरान् तमो यक्षरक्षांसि तत्कालानुगुणो भजत् ज्योतिरादिरिवा भाति संघातान् विविच्यते विन्द्यन्त्यात्मानमात्मस्थं मथित्वा कवयोऽन्ततः यदा सृक्षो पुरा आत्मनः परो रजः सृजत्येष पृथक् स्वमायया सत्त्वं विचित्रासु रिङ्गंसुरीश्वरा शयिष्यमाणस्तमः ईरयत्यसौ कालं चरन्तं सृजति सहस्रयं प्रधानपुंभ्यां नरदेव सत्कृत् या एष राजन्नपि कालीसिता सत्तं सुरानीकमिवैधयत्यतः तत्प्रत्यनीकान् सुरान् सुरप्रियो रजस्तमस्कान् प्रमिडोत्युरुश्रवा अत्रैवोदाहृतः पूर्वमितिहासः सुरर्षिणा प्रीत्या महाकृतौ राजन् पृच्छते अजातशत्रवे दृष्ट्वा महाद्भुतं राजा राजसूये महाकृतौ वासुदेवे भगवती सायुज्यं चेदिभुजा तत्रासीनं सुरसृषिं राजा पाण्डुसुतः कृतौ प्रपक्षे विस्मितमना मुनीनां शृण्वावतामिदं युधिष्ठिरुवाच अहोवत्यद्भुतं हेतिर्दुर्लभैकान्तिनामपि वासुदेवे परे तत्त्वे प्राप्तिश्चेद्यस्य विद्युषा एतद्वेदितुमिच्छामः सर्व एव वयं मुने भगवन्निन्दया वेनो द्विजस्तमसि पातितः दमघोषसुतः पाप आरभ्य कल्पभाषणात् सम्प्रत्यमर्षि गोविन्दे दन्तवक्त्रस्य दुर्मतिः सप्तो रसकृद्विष्णु यद्ब्रह्मं परमव्ययं श्रुतो न जातो जीवायां नान्धं विविशतुस्तमः कथं तस्मिन् भगवती दुरवग्राहधामनि
पश्यतां सर्वलोकानां लघ्मीयतुरञ्जसा एतद्भ्राम्यति मे बुद्धिर्दीपार्षिरिव वायुना ब्रूयेद तदद्भुतमं भगवांस्तत्र कारणं श्रीशुकुवाच राजस्तद्वचाकर्ण्य नारदो भगवान् ऋषि तुष्टा प्राह तमाभासृणवत्यास्तत्सदः कथा नारदुवाच निन्दन्नस्तव सत्कारण्यकारार्थं कलेवरं प्रधानपर्यो राजन् विवेकेन कल्पितं हिंसा तदभिमानेन दण्डपारुष्योर्यथा वैषम्यि भूतानां ममाहमिति पार्थिवायन्निबद्धोऽभिमानोऽयं तद्वधात् प्राणिनां वधात् तथा नायस्य कैवल्याद् अभिमानोऽखिलात्मना परस्य दम कर्तुर्हिंसा केनास कल्प्यते तस्माद्वैराननुबन्धेन निर्वैरेण भयेन वा स्नेहात् कामेन वा युज्यात् कथश्चिन्नेक्षते पृथक् यथा वैरानुबन्धेन मर्त्यस्तन्मयतां यात् न तथा भक्तियोगेन इति मे निश्चिता मति कीटापे संस्कृता रुद्धा कुण्ड्यायां तमनुस्मरन् सन्दव्यभययोगेन विन्दते तत्स्वरूपताम् एवं कृष्णे भगवती मायामनुजैश्वर्ये वैरेण पूतपापमानस्तमापुरनुचिन्तया कामाद्वेषाद्भयाद् स्नेहाद्यथा भक्तेश्वरे मनः आवेश्य तदहं हित्वा बहवस्तद्गतिं गता गोप्य कामाद् भयात् कंसो द्वेषाचाद्यादयो नृपा सम्बन्धाय वृष्णया स्नेहाद्वयं भक्त्या वयं विभो कथमोऽपि न वेना स्यात् पञ्चानां पुरुषं प्रति तस्मात् केनापि उपायेन मनः कृष्णे निवेशेत मात्र सेयो वश्चैदो दन्तवक्त्रस्य पाण्डवा पार्षद प्रवरो विष्णोर्विप्र सापादात् पदाच्युतो युधिष्ठिरुवाच कीदृशा कस्य वासापो हरिदासाभिमर्शना अश्रद्धेय एवा भाति हरेरेकान्तिनां भवः देहेन्द्रियसुहीनानां वैकुण्ठपुरवासिनां देहसम्बन्धसम्बद्धं एतदाख्यातुमर्हसि नारदुवाच एकदा ब्राह्मणा पुत्रा विष्णुर्लोकं यदृच्छया सनन्दनादयो जगमुश्चरन्तो भुवनत्रयं पंचषड्ढायार्भावा पूर्वेषामपि पूर्वजाः दिग्वावाससाशिशून् मत्वा दास्थौ तान् प्रत्यसेधताम् असपन् कुपिता एवं युवां वासं न चारता रजस्तमोभ्यां रहिते पादमूले मधुदिशा पापिष्ठामासुरीं योनिं वालिसौ यातमास्वता एवं सप्तौ स्वभवनात् पतन्तौ ते कृपालुभिः प्रोक्तौ पुनर्जन्मभिर्वां त्रिभिलोकाय कल्पतां जज्ञातयितौ दिते पुत्रौ दैत्यदानववन्दितौ हिरण्यकशिपूर्ज्येष्ठो हिरण्याक्षोऽनुजस्तथा हतो हिरण्यकशिपुर्हरिणा सिंहरूपिणा हिरण्याक्षो धरोद्धारे बिभ्रतां सौकरं वपुः हिरण्यकशिपुपुत्रं प्रह्लादं केशवप्रियं जिह्वासुरकरोन्नानां यातनामृतहेतवे सर्वभूतात्मभूतं तं प्रशान्तं समुदर्शनं भगवत्तेजसा स्पृष्टं न शक्नोदन्तमुद्दमयः ततस्तौ राक्षसौ जातौ केशिन्यां विश्रवसुतौ रावणा कुम्भकर्णस्य सर्वलोकोपतापनौ तत्रापि राघवो भूत्वा नैहन्नञ्छापमुक्तये रामवीर्यं श्रोष्यामि त्वं मार्कण्डेयमुखात् प्रभो तावेव क्षत्रियौ जातौ मातृसृजात्मजौ तव अधुना शापनिर्मुक्तौ कृष्णचक्रहतान् हसौ
वैरानुबन्धतीव्रेण ध्यायेनाच्युतसात्मतां नीतौ पुनर्हरे पार्श्वं जग्मतुर्विष्णुर्पार्षदौ युधिष्ठिरुवाच विदेशोदयिते पुत्रे कथमासीन्महात्मनि ब्रूहि मे भगवन्नेह प्रह्लादस्याच्युतात्मता। इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां सप्तमस्कन्धे प्रह्लादचरितक्रमे प्रथमोऽध्यायः। बोले वृन्दावन बिहारी लाल जी की जय। अथ द्वितीयोऽध्यायः। नारद उवाच भ्रातैवं विनिहते हरिणा क्रोडमूर्तिना हिरण्यकशिपुराजन्यपर्यतप्य दृशासुषा आह चेदं रुषा गुरुणा सन्दष्टदशनच्छदः कोपोज्वलद्भ्यां चक्षुर्भ्यां निरीक्षन् ध्रुवमम्बरं करालदृष्टों दृष्टया दुष्प्रेक्ष्य भ्रुकुटीमुखा शूलमुद्यस्य सदसि दानवानीदमब्रवीत् भो भो दानव दयेतेया द्विमूर्धस्त्रक्षसग्वरः शतबाहो हयग्रीवो नमुषे पाकैल्वल विप्रचित्ते मम वचः पुलो मनसकुनादयः शृणुतानन्तरं सर्वे क्रियतामाशुमाचिरं सपत्नैर्घातिता क्षुद्रैर्वाता मे दयिता श्रूयते पार्श्वग्राहेण हरिणा समेनाप्युपधावनैः तस्य त्यक्तस्वभावस्य गृहेण मायावनौकसा भजन्तं भजमानस्य बालस्येवा स्थिरात्मनः मक्षूलभिन्नग्रीवस्य भूरिणा रुधिरेण वै रुधिरप्रियं तर्पयिष्ये भ्रातरं मे गतव्यथा। तस्मिन् कूटे अहिते नष्टे कृतमूले वनस्पतौ विटपा इव शुष्यन्ति विष्णुप्राणादिवौकसा तावाद्यात् भुवं यूयं विप्रक्षत्रसमेधितां सूदयध्वं तपोयज्ञस्वाध्याय व्रतदानिना विष्णुर्द्विजक्रियामूलो यज्ञो धर्ममयः पुमान् देवर्षि पितृभूतानां धर्मस्य च परायणम् यत्र यत्र दिशागावो वेदावरणाश्रमा क्रियाः तं तं जनपदं यातं सन्दीपयत् वृक्ष्यत इति मे भरतनिर्देशम् आदाय शिरसाधृताः तथा प्रजानां कदनं विदतु कदनप्रिया पुरग्रामो व्रजोद्यानं क्षेत्रारामाश्रमाकरान् खेटखरवटघोषांस ददहु पत्तनानिशा केचित् खनित्रैर्विविधैर्सेतुपाकारो गोपुरान् आजीव्यांशिक्षुर्वृक्षान् केचित् परशुपाणयः प्रादह्य शरण्यान्ये प्रजानां ज्वलितोल्मुखैः एवं विप्रकृते लोके दैत्येन्द्रानुचरैर्मुहा दिवं देवा परित्यज्य भुवि चेरुर्लक्षिता हिरण्यकशिपुर्भ्राता सम्पद्रेतस्य दुःखितः कृत्वा कटोदकादीन् भ्रातृपुत्रान् सान्त्वयत् शकुनिं संवरं दृष्टं भूतसन्तापनं मृगम् कालनाभं महानाभं हरिश्रमश्रुमथोत्कचं तन्मातरं रुषाभानुं दितिं च जननीं गिरा श्ललक्षणया देशकालज्ञ इदमाह जनेश्वरा हिरण्यकशिपुरुवाच अम्बाम्ब हे वधूपुत्रा वीरं मार्हत शोचितुं रिपोरभिमुखे श्लाघ्या शूराणां वधीप्सिता भूतानामि संवासा प्रपायामिव सुव्रते दैवेनैकत्र नीतानाम् उन्नतीनां स्वकर्मभिः नित्यात्मा वयः शुद्धा सर्वगा सर्ववित्परा दत्ते असावात्मनो लिङ्गं मायया विसृजन् गुणान् यथाम्बसा प्रचलतां तरवोऽपि चलाइव चक्षुषा भ्राम्यमाणेन दृश्यते चलति बभू एवं गुणैर्भ्राम्यमाणे मनस्य विकलः पुमान् याति तत्साम्यतां भद्रे लिङ्गो लिङ्गवानिव
एष आत्मविपर्यासो ह्यलिङ्गे लिङ्गभावना एष प्रिया प्रियर्योगो वियोगः कर्म संसृति सम्भवस्य विनाशस्य लोकशोकस्य विविधस्मृता अविवेकस्य चिन्ता च विवेका स्मृतिरेव च अत्रापि उदाहरन्तीमम् इतिहासं पुरातनं यमस्य प्रेतबन्धूनां संवादं तं निबोधत ऊषी नरेषु हूद्राजासु यज्ञ इति विश्रुता सपत्ने निरतो युद्धे ज्ञातयस्तमुपासत विशीर्णरत्नकवचं बिभ्रष्टाभरणस्रजं शरणभिर्हृदयं शयानं स्रगाविलं प्रकीर्णकेशं ध्वस्ताक्षं रभसा दष्टदक्षदं रजाकुण्ठमुखाम्भोजं छिन्नायुधं भुजं वृधे उसी नरेन्द्रं विधिना तथाकृतं पतिं महिष्या प्रसमीक्ष्य दुःखिता हतास्मनाथेति करैरुरुभृशं हृन्तोऽपि मुहुस्तत्पदयोरुपापतन् रुदत्य उच्चैर्दयिताङ्घ्रपङ्कजं सिञ्चन्ति यस्त्रैः कुचकुङ्कुमारुणैः विस्रस्तकेशाभरणासु च मृणा सृजन्त आक्रन्दनया विलेपिरे अहो विधात्रा करुणेन न प्रभो भवान् प्रणीतो दृशदृगगोचरां दशाम् उनीशिनारायणमसि वृत्तिदः पुरा कृतोऽधुनायेन शुचां विवर्धना त्वया कृतज्ञेन वयं महीपते कथं विनाश्याम सुहृत्तमेन ते तत्रानुयानं तव वीरपादयो शुश्रूषतीनां दिशयत्र यास्यसि एवं विलपतीनां वै परिग्रहं मृतं पतिम् अन्निच्छन्तीनां निर्हारं वरकोऽवस्थं सन्न्यवर्तत तः प्रेतबन्धूनम् आश्रित्य परदेवितम् आहतान् बालको भूत्वा यमः स्वयमुपागतः यमुवाच अहो अमीषां वयसाधिकानां विपश्यतां लोकविधिं विमोहा यत्रागतस्तत्र गतं मनुष्यं स्वयं सधर्मा अपि शोचयन्त पारतम् अहो वयं धन्यतमा यदत्र त्यक्ता पितृभ्यः न विचिन्तयाम अभक्ष्यमाणा अबलावृकाद्भिः सरक्षिता रक्षति यो हि गर्भे या इच्छये सा सृजतीदमव्ययो स एव रक्षत बलम्भुते च यः तस्या बला क्रीडमाहुरीसुतु चराचरं निग्रहसङ्ग्रहे प्रभु पथिच्युतं तिष्ठति दिष्टरक्षितं गृहे स्थितं तद्विहितं विनश्यति जीवत्यनाथोऽपि तदीक्षितो वने गृहेऽपि गुप्तोऽसि हतो न जीवति भूतानि तस्तैर्निजयोनिकर्मभिर्भवन्ति काले न भवन्ति सर्वसा न तत्र आत्मा प्रकृतावपि स्थितस्तस्या गुणैरन्यतमो निबध्यते इदं शरीरं पुरुषस्य मोहजं यथा पृथक् भौतिकमीयते गृहं यथोदकै पार्थिवतैजसैर्जनः कालेन जातो विकृतो विनश्यति यथा नलो दारुषभिन्नयीयते यथा नीलो देहगतः पृथक् स्थिता यथा नभः सर्वगतं न संजते तथा पुमान् सर्वगुणाश्रयः परं सुयज्ञो नन्वयं सेते मूढा यमनुशोचस्थ या श्रोता यो अनुवक्तेः स न दृश्येत कर्हिषित् न श्रोता नानुवक्तायं मुकोऽप्यत्र महानसु यस्तुहेन्द्रियमानात्मा सा चान्या प्राणदेहयो भूतेन्द्रियमनोलिङ्गान् देहानुच्चावचान् विभो भजत्युत्सृजति ह्यनस्तच्चापि स्वेन तेजसा यावल्लिङ्गानुतो ह्यात्मा तावत् कर्मनिबन्धनं ततो विपर्ययः क्लेशो मायायोगोऽनुवर्तते
वितथाभिनिवेशोऽयं यद्गुणेष्वदृग्वचा यथा मनोरथा स्वप्ना सर्वमेन्द्रियकं वृषा अथ नित्यं वा नेह शोचन्ति तद्विदः नान्यथा शक्यते कर्तुं स्वभावा शोचतामिति लुब्धको विपने कश्चित् पक्षिणां निर्मितोऽन्तका वितत्यजालं विदते तत्र तत्र प्रलोभयन् कुलिङ्गमिथुनं तत्र विचरत् समदृश्यत तयो कुलिङ्गीः सहसा लुब्धकेन प्रलोभिता सा सजत् शीचस्तन्त्यां महिषी कालयन्त्रिता कुलिङ्गिस्तां तथापन्नां निरीक्ष्य भृशदुःखिता स्नेहाद्कल्पः कृपणां पर्यदेवयत् अहो वकरुणो देवास्त्रिया करुणया विभुः कृपणं मानुषोचन्त्या दीनया किं करिष्यति कामं नयतु मा देवा किमर्धेनात्मनो हि मे दीनेन जीवता दुःखं वनेन विदुरायुषा कथं त्वजात पक्षांस्तान् मातृहीनान् विभर्म्यहं मन्दभाग्या प्रतीक्षन्ते नीडे मे मातरं प्रजाः एवं कुलिङ्गं विलपन्तमारात् प्रिया वियोगातुरमश्रुकण्ठं स एव तं शाकुनिकः शरेण विव्याधकालप्रहीतो विलीनः एवं यूयं पश्यन्त आत्मापायमबुद्धयः नैनं प्राप्स्यति शोचन्त्याः पतिं वर्षशतैरपि हिरण्यकशिपुरुवाच बाल एवं प्रवदति सर्वे विस्मितचेतसा ज्ञातयो मे निरे सर्वं नित्यं मये यथोत्थितं यं एतदुपाख्यायत्रैवान्तर्धीयत ज्ञातयोऽपि सुयज्ञस्य चक्रुर्यत् साम्परायिकं तथा शोचत मा यूयं परं चात्मानमेव च कात्मा का परोऽत्र स्वीयः पारक्य एव वा स्वपराभिनिवेशेन विज्ञानेन देहिनां नारदुवाच इति दैत्यपतिर्वाक्यं दितिराकर्ण्य सश्नुषा पुत्रशोकं क्षणात् त्यक्त्वा तत्त्वे चित्तमधारयत् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां सप्तमस्कन्धे दितिशोकापनयनं नाम द्वितीयोऽध्यायः। बोले वृंदावन बिहारी लाल जी की जय। अथ तृतीयोऽध्यायः। नारद उवाच राजन्नजेयं जरामरम् आत्मानं प्रतिद्वन्द्वं मेघराजं व्यदित्सत् सतेपे मन्दरद्रोण्यां तपः परं दारुणम् ऊर्ध्वबाहुर्नभो दृष्टिपादाङ्गुष्ठाश्रितावनिः जटादिधीतिभिर्रेजे संवर्तार्कायिवांशुभिः तस्मिंस्तपस्तप्यमाने देवास्थानानि भेजिरे तस्य मूर्ध्ना समुद्भूता सधूमो अग्निस्तपोमयः तिर्यगूर्ध्वमधो लोकान् तपद्विषगीरता चक्षुर्भुर्नद्युदन्वन्तः सद्दीपादृशालभूः निपेतु सह ग्रहास्तारा जज्ज्वलस्व दिशो दश तेन तप्ता दिवं त्यक्त्वा ब्रह्मलोकं ययुसुराः धात्रे विज्ञापयामासुर्देवदेव जगत्पते दैत्येन्द्र तपसा तप्ता दिवि स्थातुं न शक्नुमः तस्य चोपशमं भूमं विदेहि यदि मन्यसे लोकानायामन्नङ्क्षन्ति बलिहारास्तवाभिभो
तस्यायं किल सङ्कल्पशरतो दुश्चरं तपः श्रूयतां किं न विदितस्तद्वाथापि निवेदितः सृष्ट्वा चराचरमिदं तपोयोगसमाधिना अध्यास्ते सर्वधिष्णेभ्यः परमेष्ठि निजासनं तदहं वर्धमानेन तपोयोगसमाधिना कालात्मनो सनित्यत्वात् साधयिष्ये तथात्मना अन्यथेतं विधास्येऽहं यथा पूर्वं ओजसा किमन्ये कालनिर्धूतैः कल्पान्ते वैष्णवादिभिः इति शुश्रुमुनिर्बन्धं तपः परमम् आस्थिता विदत्तत्स्वानन्तरं युक्तं स्वयं त्रिभुवनेश्वरा तवासनं द्विजगवां पार्वमेष्ठं जगत्पते भवाय श्रेयसे भूते क्षेमाय विजयाय च इति विज्ञापितो देवैर्भगवानात्मभूनृप परितो भृगुदक्षाद्ययौ दैत्येश्वराश्रमं नाददर्श प्रतीक्षन्नं वल्मीकतृणकीचकैः पिपीलिकाभिराचीर्णं मेदस्तुङ्गं मांसशोणितं तपन्तं तपसा लोकान् यथा भ्रापिहितं रविं विलक्ष्य विस्मिता प्राह प्रहसन्हंसवाहन ब्रह्मोवाच उत्तिष्ठोत्तिष्ठ भद्रं ते तपः सिद्धोऽसि काश्यप वरदोऽहमनुप्राप्तो व्रियतामीप्सितो वरः अद्राक्षमहमेतत्ते हृत्सारं महदद्भुतं दंसभक्षितदेहस्य प्राणा ह्यस्ति सुसेरते नैतत्पूर्वर्षशकुर्न करिष्यन्ति चापरे निरम्बुर्धारयेत् प्राणान् को वै दिव्यसमासतं व्यवसायेन तेनेन दुष्करेण मनस्विनां तपोनिष्ठेन भवता जितोऽहं दितिनन्दना ततस्त आशिषः सर्वा ददाम्यसुरपुङ्गवामर्तस्य ते अमर्तस्य दर्शनं नाफलं मम नारदुवाच इति युक्त्वादिभवो देवो भक्षिताङ्गं विपीलकैः कमण्डलुजलेनौक्ष्य दिव्येनामुघरादशा सा तत्कीचकवल्मीकात् सहोजो बलान्वितः सर्वावयवसम्पन्नो वज्रसन्ननो युवा उत्थितस्तप्तहेमाभो विभावो सुरिवेधसः सह निरीक्ष्याम्बरे देवं हंसवाहमवस्थितं ननाम शिरसा भूमौ तद्दर्शनमहोत्सवः उत्थाय प्राञ्जलिर्प्रवैक्ष्यमाणो दृशा विभुं हर्षाश्रुपुलकोद्भेदो गिरा गदया गृणात् हिरण्यकशिपुरुवाच कल्पान्ते कालसृष्टेन यो वन्देन तमसावृतम् अभिव्यनग जगदिदं स्वयं ज्योतिः स्वरोचिषा आत्मना त्रिवृता चेदं सृजत्यवती लुम्पति प्रजासत्त्वमोधाम्नि पराय महते नमः नमाद्याय बीजाय ज्ञानविज्ञानमूर्तये प्राणेन्द्रियमनोबुद्धिर्विकारैर्व्यक्तिमयूयसे त्वमीश से जगतस्तस्थुस्स प्रायेण मुख्येन पतिः प्रजानां चित्तस्य चित्तमनेन्द्रियाणां पतिर्महान् भूतगुणाशये सा तं सप्ततन्तून् वितनोषि तन्मात्रया चातुर्होर्तकविद्यया च त्वमेवात्मा आत्मवतामनादिरन्तपारा कविरन्तरात्मा त्वमेव कालो निमिषो जनानामायुर्लवायद्यावयवेक्षिणोऽसि कूटस्थ आत्मा परमेष्ठ्यजो महांस्त्वां जीवलोकस्य च जीवयात्मा त्वत्तः परं न परम् अप्यनेजदेजज्ज किञ्चित् व्यतिरिक्तमस्ति विद्याकलास्ते तनवस्य सर्वा हिरण्यगर्भोऽसि बृहत्त्रिपृष्ठा व्यक्तं विभो स्थूलमिदं शरीरम्
इन्द्रियं प्राणमणो मनोगुणास्त्वां भुङ्गे स्थितो धामनि पारमेष्ठे अव्यक्त आत्मा पुरुषः पुराणः अनन्ताव्यक्तरूपेण येनेदम् अखिलं ततं चिच्छक्तियुक्ताय तस्मै भगवते नमः। यदि दास्यस्मभिमतान् वरान् मे वरदोत्तमं भूतेभ्यस्त्वद्दिसृष्टेभ्यो मृत्युर्मा भून्मं प्रभो नान्तर्बहिर्दिवा नक्तं मन्यस्मदमा नान्तर्बहिर्दिवा नक्तं अन्यस्मादपि चायुधै न भूमौ नाम्बरे मृत्युर्न ननैर्न मृगैरपि व्यसुभिर्वासुमद्भिर्वासुरासुरमहोरगैः अप्रतिद्वन्द्वतां युद्धे ऐकपत्यं च देहिनां सर्वेषां लोकपालनां महिमानं यथात्मनः तपोयोगप्रभावाणां यन्निरीक्षति कर्हिचित्। इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां सप्तमस्कन्धे हिरण्यकशिपोर्वयाचनं नाम तृतीयोऽध्यायः। बोलिए वृंदावन बिहारी लाल जी की जय। अथ चतुर्थोऽध्यायः। नारद उवाच एवं व्रतः शतधृतिहिरण्यकशिपोरथ प्रादात्तपसा प्रीतो वरांस्तस्य सुदुर्लभान् ब्रह्मोवाच ताते मे दुर्लभा पुंसां यान् वृणीषे वरान् मम तथापि वितराम्यङ्गे वरान् यद्यपि दुर्लभान्। ततो जगाम भगवान् मोहानुग्रहो विभु पूजितोऽसुरवरेण स्तूयमानः प्रजेश्वरैः। एवं लब्धवरो दैत्यो बिभ्रदेममयं वपु भगवत् करोतु देशं भ्रातुर्वधमनुस्मरन् सा विजित्य दिशा सर्वा लोकांस त्रीन् महासुराः देवासुरमनुष्येन्द्रियान् गन्धर्वगरुडोगान् सिद्धचारण विद्याध्रानसीन् पितृपतीन् मनून् यक्षरक्षापिशाचेशान् प्रेतभूतपतीनथ सर्वसत्त्वपतीन् जित्वा वशमानीय विश्वजित् जहार लोकपालानां स्थानानि सतेजसा देवोद्यान श्रियाजुष्टम् अध्यास्ते अस्मत्रिविष्टिपं महेन्द्रभवनं साक्षात् निर्मितं विश्वकर्मणा त्रैलोक्यलक्ष्म्यायतनम् अध्युवासाखिलधिमत् यत्र विद्रुमसोपाना महामारकता भुवा यत्र स्फाटिककुण्डानि वैदुर्यस्तम्भपङ्क्तयः यत्र चित्रवितानानि पद्मरागासनानि च पयाफेन निभासय्या मुक्तादाम परीक्षिताः पूजद्भिर्नूपुरैर्देव्याः शब्दयन्त्यैतस्ततः रत्नस्थलीषु पश्यन्ति सुदति सुन्दरं मुखं तस्मिन् महेन्द्रभवने महाबलो महामना निर्जितलोकैकराट् रेमे अभिवन्द्याङ्घ्रियुगः सुरादिभिः प्रातापितैरुर्जितचण्डशासना तमङ्गमत्तं मधुनोरुगन्धिना ब्रवीत्ताम्राक्षमशेषधिष्णया उपासतोपायनपाणिभिर्विना त्रिभिस्तपो योगबलौजसां पदं जगुर्महेन्द्रासनमोजसा स्थितं विश्वावसुस्त्वम्बुरुस्मदादया गन्धर्वसिद्ध्यारिषुस्तुवन्मुहुर्विद्याधरा अप्सरसस्य पाण्डवा स एव वर्णाश्रमभिर्कृतुर्विभुर्दक्षिणैः युज्यमानो हविर्भागान्नगृहीत स्वेन तेजसा अकृष्टपच्या तस्यासीत् सप्तदीपवती मही तथा कामदुहान्दौस्तुं नानासार्यपदं नभा रत्नाकारास्य रत्नौघांस्तत्पत्न्यः
क्षारासीधुधृतक्षौद्रदधीक्षीरामृतोदकाः शैलाद्रोणीभिराक्रीडं सर्वत्रिषु गुणान् द्रुमाः दधार लोकपालानामेकमेव पृथक् गुणान् साहित्यं निर्जितकुबेकराडि विषयान् प्रियान् यथोपजोषं भुञ्जानो नातृप्यदजितेन्द्रियः एवमैश्वर्यं मत्तस्य द्रप्तस्योक्षास्त्रवर्तिनः कालो महान् व्यतीयाय ब्रह्माशापमुपेयुषु तस्योग्रदण्डसंविघ्ना सर्वे लोकासपालकाः अन्यत्रा लब्धशरणाः शरणं ययुरच्युतं तस्यै नमोऽस्तु काष्ठाय यत्रात्मा हरिरीश्वरा यद्गत्वा न निवर्तन्ते शान्ताः सन्न्यासिनो मूलाः इति ये संयतात्माना समाहितधियो मूलाः उपतस्थुर्ऋषिकेशं विनिद्रा वायुभोजना तेषामाविर्भूद्वाणी अरूपा मेघनिस्वना सन्नादयन्ती ककुभा साधूनां भयङ्करी मा भयष्टविबुधश्रेष्ठा सर्वेषां भद्रमस्तु वः मद्दर्शनं हि भूतानां सर्वश्रेयोपपत्तये ज्ञानमेतस्य दौरात्म्यं दैतेयापसदस्य च तस्य शान्तिं करिष्यामि कालं तावत् प्रतीक्षत यदा देवीषु वेदेषु गोषु विप्रेषु साधुषु धर्मे मयि च विद्वेषे सवा आसु विनश्यति निर्वैराय प्राशान्ताय सुताय महात्मने प्रह्लादाय यथा द्रुह्येधनिष्येऽपि वरोर्जितं नारदुवाच इति युक्ता लोकगुरुणा तं प्रणम्य दिवौकसा नैवर्तन्त गतोद्वेगा मे निरेशासुरं मतं तस्य दैत्यपतेः पुत्राश्चत्वारः परमाद्भुताः प्रह्लादो भून्महांस्तेषां गुणैर्महदुपासका ब्रह्मण्या शीलसम्पन्नः सत्यसन्धो जितेन्द्रियः आत्मवत् सर्वभूतानाम् एका प्रियसुहृत्तमा दासवत्सन्नतार्यग्भि पितृव दीनवत्सला भ्रातृवत् सदृशे स्निग्धो गुरुशीश्वरभावना विद्यार्थरूपजन्माढ्यो मानस्तम्भविवर्जितः नोद्विग्नचित्तो व्यसनेषु निःस्पृहा श्रुतेषु दृष्टेषु गुणेषु वस्तुदिक् दान्तेन्द्रियप्राणशरीरधि सदा प्रशान्तकामो रहितासुरोऽसुरः यस्मिन् महद्गुणा राजन् गृह्यन्ते कविभिर्मुहा न ते अधुनापि धीयन्ते यथा भगवतीश्वरे यं साधुगाथा सदसि रिपोऽपि सुरानप प्रतिमानं प्रकुर्वन्ति किमुतान्ये भवादृशा गुणैरलं सङ्ख्यैर्माहात्म्यं तस्य सूच्यते वासुदेवे भगवती यस्य नैसर्गिकी रतिः न्यस्यति क्रीडनको बालो जडवतन्मयस्तया कृष्णग्रह गृहीतात्मा न वेद जगदीदृशम् आसीनः पर्यटन् शयानः प्रपीबन् भुवन् नानुसन्धन्त एतानि गोविन्द परिरम्भिता कच्चिद् रुदति वैकुण्ठचिन्ता सबलचेतना कश्चिद् दशति तच्चिन्तानाह्लाद उद्घाटयति क्वचित् नदति क्वचित् उत्कण्ठो विलज्जो नृत्यति क्वचित् तद्भावनायुक्तस्तन्मयो अनुचकारः क्वचित् पुलकस्तूष्णीमास्ते संस्पर्शनिवृतः आस्पन्दनप्रणयानन्दश्लीलामीलिते क्षणः सा उत्तमश्लोकपदारविन्दयो निर्सेवया या किञ्चन सङ्गलब्धया तन्मन्परं निर्वृतिमात्मनो मुहुर्दुसङ्गदीयान्यमनः समं व्यधात्
तस्मिन् महाभागवते महाभागे महात्मनि हिरण्यकशिपुराजन्य करोदघमात्मजे। युधिष्ठिरुवाच देवर्षेदतीक्षामो वेदितुं तव सुब्रत यदात्मजाय शुद्धाय पिता दात साधवेर्गं पुत्रान् प्रतिकूलान् स्वान् पितरा पुत्रवत्सला उपालभन्ते शिक्षार्थं नैवागम् अपरो यथा किमुतानुवसान् साधून् तादृशान् गुरुदेवतान् एतद् कौतूहलं ब्रह्मन्नस्माकं विधं प्रभोः पितुः पित्राय यद्वेषो मरणाय प्रयोजितः। इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां सप्तमस्कन्धे प्रहलाद चरिते चतुर्थोऽध्यायः। बोले वृंदावन बिहारी लाल जी की जय। अथ पंचमोऽध्यायः। नारद उवाच पौरोहित्याय भगवान् वृतः काव्याखिलासुरैः शरणामरकौ सुतौ तस्य दैत्यराज्यगृहान्तिके तौ राज्ञा प्रापितं बालं प्रह्लादं नयकोविदं पाठयामासुतुः पाठन्यन्यांसासुरबालकान् यत्तत्र गुरुणा प्रोक्तं शुश्रूषे अनुपपाठ च न साधु मनसा मेने स्वपरासद्ग्रहाश्रयम् एकदा सुरराटपुत्रम् अङ्कमारोप्य पाण्डवा पप्रच्छ कथ्यतां वत्स मन्यते साधु यद्भवान्। प्रह्लादुवाच तत्साधु मन्ये सुरवर्यं देहिनां सदा समुद्विग्नधियां सद्गृहात् हित्वात्मपातं गृहमन्धकूपं वनं गतो यद्धरिमाश्रयेत्। नारदुवाच श्रुत्वा पुत्रगिरो दैत्याः परपक्ष समाहिताः जहास बुद्धिर्बालानां विद्यते परबुद्धिभिः सम्यग् विधार्यतां बालो गुरुगेः द्विजातिभिः विष्णुपक्षे प्रतीक्षणैर्न विद्येतास्ते धीर्यथा गृहमानीतमाहूय प्रह्लादं दैत्ययाजकाः प्रशस्त्रलक्ष्णया वाचा सम्पृच्छन्त सामभिः वत्स प्रह्लाद भद्रं ते सत्यं कथय मामृषा बालानति कुतुस्तुभ्यमेष बुद्धिविपर्यया बुद्धिभेदा परकृत उताहोते सोऽसतो भवत् वर्ण्यतां श्रोतुकामानां गुरूणां कुलनन्दन। प्रह्लादुवाच स्वःपरश्चेत् सद्ग्राहा पुंसाः जन्माया कृता विमोहितधियां दृष्टस्तस्मै भगवते नमः। स यदानुव्रता पुंसा पशुबुद्धिर्विद्यते अन्येषु तथान्योऽहमिति भेदगता सती स एष आत्मा स्वपरेत बुद्धिभिर्दुरत्यानुक्रमणो निरूप्यते। मुह्यन्त यद्वर्तमनिवेदवादिनो ब्रह्मादयो ह्येष विनन्ति मे मतिं यथा भ्राम्ययतयो ब्रह्मन् स्वयमाकर्षसन्निधौ तथा मे विद्यते चेतश्चक्रपाणैर्यदृक्षया। नारदुवाच एतावद् ब्राह्मणायोक्त्वा विजराम महामतिः तं निर्भयतर्स्यार्थ कुपितः स दीनो राजसेवकः आनीयतामरे वेत्रमस्माकमयं संस्करः कुला अङ्गारस्य दुर्बुद्धे चतुर्थोऽस्योदितः दत्तमा दैतेय चन्दनवने जातोऽयं कण्टकद्रुमः यन्मूलोन्मूलपरशोर्विष्णुर्नालायितोऽर्भकः इति तं विविधोपायैर्भिषयंस्तर्जनादिभिः प्रह्लादं ग्राहयामास त्रिवर्गस्योपपादनं। ततेनं गुरुर्ज्ञात्वा ज्ञायगेयचतुष्टयं दैत्येन्द्रं दर्शयामास मातृमृष्टमलङ्कृतं पादयोः पतितं बालं प्रतिनन्द्याशिषासुरा परिस्वज्य चिरं दूर्भा परं पापनिर्वितम् आरोप्याङ्कमग्नाय मूर्धन्य शुक्लाम्बुभिः
आशिषिञ्चन् विकसद्वक्त्रम् इदमाह युधिष्ठिरा। हिरण्यकशिपुरुवाच प्रह्लादान्युचितात स्वधीतं किञ्चित् उत्तमम् कालेनैतावतायुष्मन् यदशिक्षत गुरोर्भवान्। प्रह्लादुवाच श्रवणं कीर्तनं विष्णोर्स्मरणं पादसेवनम् अर्चनं वन्दनं दास्यं सख्यम् आत्मनिवेदनम् इति पुंसार्पिता विष्णो भक्तिश्चेन्नवलक्षणा कृते भगवत्ययद्धाः तन्मन्ये अधीतमुत्तमम् निशम्ययैतत्सुतवचो हिरण्यकशिपुस्तदा। गुरुपुत्रम् उवाचेदं रुषा प्रस्फुरिताधरा ब्रह्मबन्धो किमेतत्ते विपक्षं श्रयता सता असारं ग्रहीतो बालो मामुनादृत्य दुर्मते सन्ति हे साधवे लोके दुर्मैत्रा सद्मवेषिणः तेषामुत्तेज्यघं काले रोगाः पातकिनामिव। गुरुपुत्रोवाच नामत्प्रणीतं न परप्रणीतं सुतो वदत्येष तवेन्द्रशत्रो नैसर्गिकीयं मतिरस्य राजन्नियक्ष्यमन्युं कददास्मानः। नारदुवाच गुरुणैवं प्रति प्रोक्तो भूय आह सुरः सुतं न चेद् गुरुमुखीयं ते कुतो अभद्रा सतिः मतिः। प्रह्लादुवाच मतिर्न कृष्णे परता सुतो वा मिथोऽभिपद्येत ग्रहव्रतानाम् अदान्तगोभिर्विशता तमिस्त्रं पुनः पुनः सर्वितश्रवणानाम् न ते विदुः स्वार्थगतिं हि विष्णुः दुराशया ये बहिरर्थमानिना अन्धा यथान्धैरुपनीयमाना वाची सतन्या मुर्दा विबन्धा नैषामतिस्तावदुरुक्रमाङ्घ्रि स्पृशत्यनर्थापगमो यदर्था महीयसां पादरजोऽभिषेकम् निष्किञ्चनानां न वृणीत यावत् इत्युक्तो परतं पुत्रं हिरण्यकशिपुरुषा अन्धीकृतात्मा सोतसङ्गानि नरस्यत महीतले आहामरुषाविष्टा कासायीभूतलोचनः वध्यतामा स्वयं वद्यो निःसार्यत नैरिताः अयं मे भ्रातः सोऽयं हित्वा स्वानुसुहृदो वदमा पितृव्यह्नन्तुर्यापादौ विष्णोर्दासवदर्शति विष्णोर्वा साध्वसौ किं नु करिष्यत्यसमञ्जसः सौहृदं दुस्त्यजं पित्रोर्हाद्यं पञ्चहायनः परोपत्यं हितकृत्य दौषधं स्वदेहजोऽप्यामयवत्सुतो हिता छिन्द्यात् अङ्गं यदुतात्मनो हितं शेषं सुखं जीवति यद्विवर्जनात् सर्वैरुपायैर्हन्तव्या सम्भोजशयनासनैः सुहलिङ्गधरं शत्रुर्मुर्देष्टिमेन्द्रियं नैरितास्ते समादिष्टा भर्ता वै शूलपाणया दिग्मदृष्टिकरालास्यास्तां रश्मश्रुशिशिरोरुहा नदन्तु भैरवान्नादांसिद्धिविन्धीति वादिना आसीनं चाहनैः शूलैः प्रह्लादं सर्वमर्मसु परे ब्रह्मण्यनिर्देशे भगवत्यखिलात्मनि युक्तात्मन्यफला आसन्नपुण्यस्यैव सत्क्रियाः प्रयासे पहते तस्मिन् दैत्येन्द्रः परशङ्कितः चकार तद्वधोपायान् निर्बन्धेन युधिष्ठिर दिग्गजैर्दन्दशूकस्य अविचारावपातनैः मायाभिसन्निरोधस्य गरदा
नैर्भोजनैः वा यज्ञसलिलै पर्वतक्रमणैरपि न ससाके यदा हन्तुमुपाममसुरः सुतं चिन्तां दीर्घतमं प्राप्तस्तत्कर्तुं नाभ्यपद्यत एस्मे बहवः साधुक्तो बधोपायाश्च निर्मिताः तैस्तैर्द्रोहैरसद्धर्मैर्मुक्ता स्वेनैव तेजसा वर्तमानो विदुरे वै बालोऽप्यजडधीरयं न विस्मरति मे अनार्यं सुनस्येपैव प्रभु अप्रमेयानुभवावो अयं कुतिश्चिद्भयोऽमरः नूनमेतद्विरोधेन मृत्युर्मे भविता नवः इति तं चिन्तया किञ्चिन्म्लानस्त्रियमधोमुखम् षण्णामर्कावौस्नसौ विविक्त इति हेवोचतु जितं त्वयैकेन जगत्त्रयं भ्रुवो वृजिं वडत्रस्तमसस्तस्धिष्णियं न तस्य चिन्तं तव नाथ चक्ष्महे न वै शिशूनां गुणसुदोषयोपदम् इमं तु पाशैर्वरुणस्य बद्ध्वा निदेहि भीतो न पलायते यथा उद्दिश्य पुंसो वयसार्यसेवया यावद्गुरुर्भार्गवागमिष्यति तथेति गुरुपुत्रोक्तमनुज्ञायेदमब्रवीत् धर्मा ह्यस्योपदेष्टव्या राज्ञां ये गृहमेधिनां धर्मर्थं च कामं च नितरां चानुपूर्वसा प्रह्लादायोचतु राजन् प्रसितावनताय च यथा त्रिवर्गं गुरुभिरात्मने उपशिक्षितं न साधु मेनेतच्छिक्षां द्वन्द्वारामोपवर्णितां यदाचार्यः परावृत्तो गृहमेधीयकर्मसु वयस्यैर्बालकैस्तत्र सोपहूतः कृतक्षणैः अथ तायंस्लक्ष्णया वाचा प्रत्याहूय महाबुधा उवाच विद्वांस तन्निष्ठा कृपया प्रसन्नैव ते तु तद्गौरवात् सर्वे त्यक्तक्रीडापदीक्षता बाला न दूषितधियो द्वन्द्वारामेरितैः हितैः पर्युपासत राजेन्द्र तन्यस्तहृदयेक्षणा तानाह करुणो मत्रो महाभागवतोऽसुरः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां सप्तमस्कन्धे प्रह्लादनुचरिते पंचमोऽध्यायः। बोले वृंदावन बिहारी लाल जी की जय। षष्ठोऽध्यायः। प्रह्लाद उवाच कौमाराचरेत प्राज्ञो धर्मान् भागवतानि दुर्लभं मानुषं जन्म तद्यपि ध्रुवम् अर्थदं यथा हि पुरुषस्य विष्णुपादोपसर्पणं यदेष सर्वभूतानां प्रियात्मेश्वरा श्रुवत् सुखमेन्द्रियकं दैत्या देहयोगेन देहिनां सर्वत्र लभते दैवादित्यता दुःखं यत्नता तत्प्रयासो न कर्तव्यो यत आयुर्व्ययः परम् न तथा विन्दते क्षेमं मुकुन्द चरणाम्बुजं ततो यतेत कुशला क्षेमाय भयमाश्रिता शरीरं पौरुषं यामन् विप्रदेत पुष्कलं पुंसो वर्षशतं ह्यायुस्तदर्थं चाजितात्मनः निष्फलं यद् सौरात्र्यासेतेन्दं प्रापिस्तमः मुग्धस्य बाले कौमारे क्रीडतो याति विंशतिः जरयाग्रस्तदेहस्तयास्तकल्पस्य विंशतिः दूरापूरेण कामेन मोहेन च बलीयसा शेषं गृहेषु सक्तस्तप्रमत्तस्यापयाति को गृहेषु पुमान् सक्तम् आत्मानं जितेन्द्रियः स्नेहपाशयदृढैर्बद्धमुत्सहेत विमोचितं को नर्ततृष्णां विसृजेत प्राणेभ्योऽपि यईप्सितायं क्रीडात्यशुभिः प्रेष्ठैस्तस्करः सेवको मणि कथं प्रियाया अनुकम्पिताया सङ्गं रहस्यं रुचिरांश मन्त्रान् शुभशुषा स्नेहसिता शिशूनां कलाक्षराणामनुरक्तचित्तः
पुत्रांस स्मरंस्ता दुहिरहृदया भ्रातन् स्वसृष्वा पितरौ च दीनौ गृहान् मनोज्ञोरुपरि छन्तांश वृत्तिश्च कुल्या पशुभृत्य वर्गान् तजेत कोशसकृदेवेहमाना कर्माणि लोभाद् वितृप्तकामा औपस्थजैवं बहुमन्यमाना कथं विरज्येत दुरन्तमोहा कुटुम्बपोषाय निजायु न बुध्यतेऽर्थं विहतं प्रमत्ता सर्वर्थतापत्रयदुःखितात्मा निर्विद्यते न स्वकुटुम्बरामा वित्तेषु नित्या विनिविष्टचेता विद्वांसदोषं परिविद्धहर्तुः प्रेत्येह चाथाप्यजितेन्द्रियस्तदशान्तकामो हरते कुटुम्बे विद्वान् पीतं दनुजा कुटुम्बं पुष्णन् सलोकाय न कल्पते वै यः स्वीयपारक्य विभिन्नभावास्तमा प्रपद्येत यथा विमूढा यतो न कश्चित् क्वच कुत्रचित्त्वादीना समात्मानमलं समर्था विमोचितं कामदृशं विहार क्रीडा मृगोऽयन्निगडो विसर्गा ततो विदूरात् पैहृत्य दैत्या दैत्येषु सङ्गं विषयात्मकेषु उपेत नारायणमादिदेवं स मुक्तसङ्गैरिषितोपवर्गा निह्यच्युतं प्रीणयतो बहवायासो वसुरात्मजा आत्मत्वात्सर्वभूतानां सिद्धत्वादिह सर्वथा परावरेषु भूतेषु ब्रह्मान्तस्थावरादिषु भौतिकेषु विकारेषु भूतेष्वसमहस्तु च गुणेषु गुणसाम्ये च गुणव्यतिकरे तथा एक एव परो ह्यात्मा भगवानीश्वरोऽव्ययः प्रत्यगात्मस्वरूपेण दृश्यरूपेण च स्वयं व्याप्य व्यापकनिर्देशो ह्यनिर्देशोऽविकल्पितः केवलानुभवानन्दस्वरूपः परमेश्वरः माययान्तहितैश्वर्यं मीयते गुणसर्गया तस्मात् सर्वेषु भूतेषु दयां कुरुत सौहृदम् आसुरं भावमुन्मुच्य यया तुष्यतद्योक्षजा दुष्टे च तत्र किमलभ्यमन्तमाद्ये किं तैर्गुणव्यतिकरादिहेषु सिद्धा धर्मादयः किं गुणेन च काञ्चितेन सारञ्जुषा चरणयोरुपगायतां नः धर्मार्थकामिति यो हवितस्त्रिवर्ग इक्षात्रयी नयतमो विविधा च वार्ता मन्ये तदेदखिलं निगमस्य सत्यं स्वात्मार्पणं सुश्रुता परमस्य पुंसः ज्ञानं तदेदममलं दुर्वापमाः नारायणो नरसुखा किल नारदाय एकान्तिनां भगवतस्तत्किञ्चनानां पादारविन्दरजसा प्लुतदेहिनां स्यात् सूत्रम् एतन्मया पूर्वं ज्ञानं विज्ञानसंयुतं धर्मं भागवतं शुद्धं नारदादेवदर्शनात् दैत्यपुत्राहौचुः प्रह्लाद त्वं वयं चापि नरतेऽन्यं विद्महे गुरुम् एताभ्यां गुरुपुत्राभ्यां बालानामपि ईश्वरौ बालस्यान्तः पुरस्थस्य महत्सङ्गो दुरन्वयः छिन्दिम्ना संशयं सौम्यं साक्षेद्विश्रम्भकारणम् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां सप्तमस्कन्धे प्रह्लादनुचरिते षष्ठो अध्यायः। बोले वृंदावन बिहारी लाल जी की जय। अथ सप्तमो अध्यायः। नारद उवाच एवं दैत्यसुतैः पृष्टो महाभागवतोऽसुरः उवाच स्मयमानस्तास्मरणमदनुभासितं प्रह्लाद उवाच पितरि प्रस्थिते अस्माकं तपसे मन्दराचलं युद्धोद्यमं परं चरुकुर्विविधा दानवान् प्रति पिपीलिकैरहिरिव दृष्ट्वा लोको प्रतापनः
पापेन पापोऽव्यचीति वादिनो वासवादयः तेषामतिबलोद्योगं निशम्यासुरयूथपा बध्यमानासुरैर्भीता दद्रुवो सरतोदिशं कलत्पुत्रं मित्राप्तान् गृहान् पशून् परीक्षदान् नावेक्षमाणास्त्वरिता सर्वे प्राणपरीप्सवा व्यलुम्पनराजसी विरमराजय काङ्क्षिणा इन्द्रस्तु राजमहिषीं मातरं मम चाग्रहीत् नियमानां भयोद्विग्नां रुदतीं कुररीमिव यद्रक्षागतस्तत्र देवर्षि ददृशे पथि प्राहमैनां सुरपते नेतुम् अर्हस्य नागसं मुञ्च महाभाग सतीं परिग्रहम् इन्द्र उवाच आस्ते अस्या जठरे वीर्यं विस्यं सुरद्विषा आस्यतां यावत् प्रस्वं मोक्षेऽर्थपदवीं गतः नारद उवाच अयं निष्किल्बिषः साक्षान् महाभागवतो महान् त्वया न प्राप्यते संस्थां अनन्तानुचरो बली इत्युक्तस्तां विहायेन्द्रो देवर्षेर्मानयन् वचा अनन्तप्रियभक्तैनां परिक्रम्य दिवं ययौ ततो नो मातर्वृषि समानीय निजाश्रमम् आश्वास्य होष्यतावत्से यावत्ते भर्तुरागमः तथेत्यवात्सीद देवर्षिरन्ति सापि कुतो भया यावद् दैत्यपतिर्घोरात् तपसो नान्यवर्तत ऋषिं पर्यचरत तत्र भक्त्या परमया सती अन्तर्वत्नी स्वगर्भस्य क्षेमायेक्षाप्रसूतये ऋषिः कारुणिकस्तस्याः प्रादादुभयमीश्वरः धर्मस्य तत्त्वं ज्ञानं जामामभ्युद्दिश्य निर्मलं तत्तु कालस्य दीर्घत्वात् स्थित्वा न मातुस्तिरोदते ऋषीणानुगृहीतं मानाधुनामप्यजहात स्मृति भवतामपि भूयान्मे यदि श्रद्ध्यते वचा वैसारधिधि श्रद्धाता श्रीबालानां शमे यथा जन्माद्याषड्मे भावा दृष्ट्वा देहस्य नात्मना फलानमिव वृक्षस्य कालेनेश्वरमूर्तिनः आत्मा नित्योऽव्ययः शुद्ध एकः क्षेत्रगयाश्रया अविक्रिया स्वदृग्हेतुर्व्यापको असंज्ञनावृतः एतैर्द्वादशभिर्विद्वान् आत्मनो लक्षणैः परैः अहं ममेत सद्भावं देहादौ मोहजं त्यजेत् स्वर्णं यथा ग्रावसु हेमकारा क्षेत्रेषु योगैस्तदभिज्ञाप्नुयात् क्षेत्रेषु देहेषु तथात्मयोगैरध्यात्मविद् ब्रह्मगतिं लभेत् अष्टौ प्रकृतया प्रोक्तास्त्र एव हि तद्गुणाः विकारा षोडशाचार्ये पुमानेकः समन्वयात् देहस्तु सर्वसङ्घातो जगतस्तुरिद्युधा अत्रैव मृगयः पुरुषो नेति नेति त्यजन् यजन अन्वयव्यतिरेकेण विवेकेनो सतात्मना सर्गस्थानसमाम्नाय विस्मृत्सद्भिर्सत्वरैः बुद्धेर्जागरणं स्वप्ना सुषुप्तिरितिवृत्तयः तायेनैवानुभूयन्ते सोऽध्यक्षा पुरुषः परा ये स्त्रीवर्णैः पर्यस्तैर्बुद्धिर्भेदैक्रियोद्भवैः स्वरूपात्मनो बुद्धेद गन्धर्वयायुमिवान्ययात् एतद्वारो हि संसारो गुणकर्म निबन्धना अज्ञानमूलोऽपार्थोऽपि पुंसा स्वप्नैवेश्यते तस्माद्वद्भिः कर्तव्यं कर्मणां त्रिगुणात्मनां बीजनिर्हरणं योगं प्रावाहो परमो दिवा तत्रोपायसहस्राणामयं भगवतोदिता यदीश्वरे भगवती यथा यैरञ्जसारथिः गुरुशुश्रूषया भक्त्या सर्वलब्धार्पणेन च
संगेन साधुभक्तानामीश्वराराधनेन च श्रद्धया तत्कथायां च कीर्तनैर्गुणकर्मणां तत्पादाम्बुरुहन्ध्यानात् तल्लिङ्गे क्षणार्हणादिभिः हरिः सर्वेषु भूतेषु भगवानानास्तईश्वरः इति भूतानि मनसा कामस्तय साधुमानयेत एवं निर्जित षड्वर्गैः क्रियते भक्तिरीश्वरैः वासुदेवे भगवती यया संलभते रतिं निशम्य कर्माणि गुणानि तुल्यानि वीर्याणि लीलातनुभिः कृतानि यदातिहर्षोत्पुलकाश्रुगदगदं प्रोत्कण्ठ उद्गायति रोति नृत्यति यदा ग्रहग्रस्तैव क्वचिदस्तया क्रन्दते ध्यायति वन्दते जनं मुहुःस्वसन्वक्ति हरे जगत्पते नारायणेतात्मगति नारायणात्ममतिर्गतत्रपः तदा पुमान् मुक्तः समस्तबन्धनस्तद्भावानुकृताशया कृतिः निर्दग्धबीजायनुसयो महीयसा भक्तिप्रयोगेण समत्यधोक्षजम् अधोक्षजालं वमिहासुहात्मना शरीरिणः संसृतिचक्रशातनम् तद्ब्रह्मनिर्माणसुखं विदुर्वदास्ततो भजध्वं हृदयहृदीश्वरं कोऽवति प्रयासो वसुरबालका हरे रूपासने स्वे हृदिच्छिद्रवत्सता स्वयस्यात्मना सख्युरुशेषदेहिनां सामान्यतः किं विषयोपपादनैरायः कलत्रं बसवासुतादयो गृहामहि कुञ्जरकोशभूतया सर्वे अर्थकामा क्षणभङ्गुरायुषा कुर्वन्ति मर्त्यस्य क्रियत्प्रियं चला एवं हि लोकाकृतिविकृतामि क्षैष्णवा सातिशयान निर्मला तस्माद्दृष्टश्रुतदूषणं परं भक्त्यैकये संभजतात्मलब्धये यदर्थकर्माणि विद्वन्मान्यसकृन्नरः करोत्यतो विपर्यासमोघं विन्द्यते फलं सुखाय दुःखमोक्षाय संकल्प इह कर्मिणः सदाप्नोति हया दुःखं मनिहाया सुखावृता कामान् काम्यते कामैर्यदर्थं हि पुरुषा स वै देहस्तु पारक्यो भङ्गुरौ यात्युपैति च किं व्यवहिता पत्यदारागारधनादयः राज्यं कोशगजामात्मं प्रत्यप्तात्मा ममतास्पदा किमेतैरात्मनस्तुच्छैः सह देहेन नश्वरैः अनर्थैरर्थसङ्कारशैल्यानन्दमहोददैः निरूप्यतां हि स्वार्था क्रियान् देहव्रतोऽसुराः निषेकादिष्वस्थासु क्लिश्यमानस्य कर्मभिः कर्माण्यारभते देहि देहेनात्मानुवर्तिना कर्मभिस्तनुते देहम् उभयं त्वविवेकतः तस्मादर्थास कामास धर्मास यदपाश्रया भजतान्निहयात्मानं मनीहं हरमीश्वरं सर्वेषामपि भूतानां हरिरात्मेश्वरः प्रिया भूतैर्मद्भक्ति स्वकृतैः कृतानां जीवसंगिता देवोऽसुरो मनुष्यो वा यक्षो गन्धर्व एव च भजन्मुकुन्दचरणं स्वस्तिमान् स्यात् यथा वयं नालं द्विजत्वं देवत्वं ऋषित्वं वासुरात्मजा प्रीडनाय मुकुन्दस्य नावृतं न बहुज्ञता न दानं न तपो निर्ज्ञानशौचं न व्रतानि च प्रीयते अमलया भक्त्या हरिरन्यन् विडम्बनं
ततौ हरौ भगवती भक्ति कुरुत दानवः आत्मौपम्येन सर्वत्र सर्वभूतात्मनीश्वरे दैतेया यक्ष रक्षांसि स्त्रियः शूद्राव्रजौकशा खगामृगाः पापजीवाः सन्ति ह्यच्युततां गताः एतावानेव लोकोऽस्मिन् पुंसा स्वार्थः परस्मृता एकान्तभक्तिर्गोविन्दे यत् सर्वत्र तदीक्षणम् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां सप्तमस्कन्धे प्रह्लादनुचरिते दैत्यपुत्रानुशासनं नाम सप्तमोऽध्यायः। बोले वृंदावन बिहारी लाल जी की जय। अथ अष्टमोऽध्यायः। नारद उवाच अथ दैत्यसुताः सर्वे श्रुत्वा तदनुवर्णितं जगुर्निर्वद्यत्वा नैव गुर्वनुशिक्षितम् अथाचार्यसुतस्तेषां बुद्धिमेकान्तसंस्थिताम् आलक्ष्य भीतस्त्वरितां राज्ञा आवेदयद् यथा श्रुत्वा तत्प्रियं दौतो दुस्सहं तन्मानयम् कोपावेशचलद्गात्रं पुत्रं हन्तुं मनोदधे क्षिप्त्वा परुषया वाचा प्रह्लादम् अतदर्हणम् आहेक्षमाणः पापेन तिरस्चीनेन चक्षुषा प्रस्रया अवनतं दान्तं बद्धाञ्जलिम् स्थितं सर्पापदाहत इव श्वसन प्रकृतिर्दारुणा हे दुर्विनीतमन्दात्मनकुलं भेदकरादम् अस्तमक्षासनोद्भूतं नेष्ये त्वादयमक्षयं क्रुद्धस्य यस्य कम्पन्ते त्रयो लोका सहेश्वरा तस्य मे अभीतवन्मूढशासनं किं बलोत्यगाः। प्रह्लादुवाच न केवलं भवतस्य राजन् स वै बलं बलिनां चापरेषां परे वरेयमी स्तरजङ्गमाये ब्रह्मादयो येन वशं प्रणीता स ईश्वरः कालोरुक्रमो स ओजोसः सत्त्वबलेन्द्रियात्मा स एव विश्वं परमः स्वशक्तिभिः सृजत्यवत्यति गुणत्रयेषा जय्यासुरं भावमिमं त्वमात्मना समं मनोधत्स्व न सन्ति विद्विषा ऋते अजितादात्मन उत्पतस्थितात् तद्विध्यनस्तस्तमहत्समहर्षणं दस्यून्यपुराषण्डविजितलुम्पतो मन्यन्ते एके स्वजितादिशो दस्जितात्मनोज्ञस्य समस्य देहिना साधो समोह प्रभवा कुता परे। हिरण्यकशिपुरुवाच व्यक्तं त्वमर्तुं कामोऽसि योतिमात्रं विकथसे मुमूर्षूणां हि मदान्मम ननु सुरविप्लवागेरायस्त्वया मन्दभाग्योक्तो मदन्यो जगदीश्वरा क्वासौ यदि स सर्वत्र कस्मात्स्तम्भे न दृश्यते सोऽहं विकथ्यमानस्य शिराकाया त्वरामि ते गोपायेत हरिस्त्वाद यस्ते शरणम् ईप्सितम् एवं दुरक्तर्मुहुर्दयरनुशासुतं महाभागवतं महासुरा खड्गं प्रज्ञोत्पतितो वरासनात् स्तम्भं तट्टाडादिबला संमुष्टिना तदैव तस्मिन्निनलोऽतिभीषणौ बभूव वेनाण्डकटाहमस्फुटत् यं वै स्वधिष्णोपगतं त्वजादयः श्रुत्वा स्वधामाप्यमङ्गमे निरे सविक्रमन् पुत्रवधेप्सुरोजसा निशम्य निह्लादमपूर्वमद्भुतम् अन्तः सभायां न ददर्श तत्पदं वितत्र सूर्येण सुरारियूथपासत्यं विधातुं निजभृत्यभासितं व्याप्तिं च भेयुते स्वखिलेषु चात्मना अदृश्यतायात्यद्भुतरूपमुद्वहन् स्तम्भसभायां न मृगं न मानुषं ससत्त्वमेनं परितोऽपि पश्यन् स्तम्भसम्मध्यादनुनिर्जिहानं नायं मृगो नापि नरो विचित्रं महो किमेतन् मृगेन्द्ररूपं मीमांसमानससमुत्थितोऽग्रतो नृसिंहरूप तदलं भयानकं प्रतप्तचामी करचण्डलोचनं स्फुरत्सटाकेशरजृम्भिताननम्
करालदृष्टं करवालचञ्चलच्छुरान्तजीवं भ्रकुटिमुखोल्बणं स्तब्धोर्ध्वकर्णं गिरिकन्धराद्भुतव्यात्यासनासं हनुवेदभीषणं दिवि स्पृशत्कायमदीर्घपीवरं ग्रीवोर्वक्षस्थलमल्पमध्यमं चन्द्रासुगौरैक्षुरितं तनूरुहैर्विस्वभुजानीकशतं नखायुधं दुरासदं निजेतिरायुधप्रवेक्रविद्रावितदैत्वदानवं प्रायेण मेयं हरिणोरुमायिना वदास्मतोनेन समुद्यतेन किम् एवं ब्रुवंस्त्वभ्यपतद्गदायुधो न धन्यनृसिंहप्रतिदैत्यकुञ्जरा अलक्षित्वग्नो पतितः पतङ्गमो यथा नृसिंहौ जशिशोऽसुरस्तदा न तद्विचित्रं खलु सत्त्वधामनि स्वतेजसा योऽनुपुराभिवत्तमा ततोऽभिपद्याभ्यहनन्महासुरो रुषा नृसिंहं गदयोर्वेगया तं विक्रमन्तं सगदं गदाधरो महोरगं ताक्षसुतो यथा गृहीत स तस्य हस्तोत्कलितस्तदासुरो विक्रीडतो यद्वदहिर्गरुत्मता असाध्वमन्यन्त्रतौकसोमराघनक्षदा भारत सर्वदीक्ष्णयपाः तं मन्यमानो निजवीर्यसङ्कितं यद्धस्तमुक्तो नृहरिं महासुरा पुनस्तमासजतखङ्गचर्मणि प्रगृह्यवेगेन जितश्रमो मृधे तं सेनवेगं शतचन्द्रवर्तमशरन्तमक्षिद्रुपर्यधो हरिः कृत्वाट्टहासं खरमुत्स्वनोल्बणं निमीलिताक्षं जगृहे महाजवं विश्वस्फुरन्तं गृह्णातुरं हरिं व्यालो यथा कुङ्कुलिसा क्षतत्वचं द्वार्युरापाद्य ददार लीलया नखैर्यथा हिं गरुणो महाभिशं संरभ्य दुष्प्रेक्ष्य कराललोचनो व्यायातनान्तं विलिहन् सजीया असृग्लवाक्तारुणकेसराननो यथान्त्रमाली द्विपहत्या हरि नखाङ्कुरोत्पाटितहत्य सरोरुहं विसृज्य तस्यानुचरानुदायुधान् अहंसमन्तान्नख शस्त्रपार्श्वैर्दोदण्डयूथोऽनुपथान् सहस्रशा शटावधूता जलदा परापतन् गृहलास्य तद्वृष्टमिमुष्टरोचिषा अम्भोदयाश्वासहता विचुक्षुः निर्वादभीता दिगिभाविचुक्षुः दौस्तत्सटोक्षिप्तविमानसङ्कुला प्रोत्सर्क्ष्मां च पदातिपीडिता शैला समुपेतुरमुष्य रंहसा तत्तेजसाखं ककुभो नरे जिरे तथा सभायामुपविष्टमुत्तमे नृपासने संवृततेजसं विभुम् अलक्षिद्वैरथमत्यमर्षणं प्रचण्डवक्त्रं नभभाज कश्चन निशम्य लोकत्रयमस्तकज्वरं तमादिदैत्यं हरिणाहतं हृदे प्रहर्षवेगोत्कलितान् नामुः प्रसूनवैर्षैर्वृषशुशुरस्त्रिया तदा विमाना वलिभिर्नभस्थलं दिदृक्ष्यतां सङ्कुलमासनाकिनां सुरानकादुन्दभयोत जग्निरे गन्धर्वमुख्याननिरुत्तुर्जुगजुगस्त्रिया तत्रोपव्रज्य विबुधा ब्रह्मेन्द्रगिरिशादया ऋषया पितरा सिद्ध्या विद्याधरमहोरगाः मनवः प्रजानां पतयो गन्धर्वाप्सरचारणाः यक्षाः किं पुरुषास्तातवेताला सिद्धकिन्नराः ते विष्णुर्पार्षदा सर्वेषु नन्दकुमादयः
मूर्धे बन्धाञ्जलिपुटासीनं तीव्रतेजसम् ईडिरे नरशार्दूलं नातिदूरचरा पृथक् ब्रह्मोवाच नतोऽस्म्यनन्ताय दुरन्तशक्तये विचित्रवीर्याय पवित्रकर्मणे विश्वस्य सर्गस्थिसंयमान् गुणैः स्वलीलया सन्दधते व्यवात्मने श्रीरुद्रवाच कोपकालो युगान्तस्ते हतोऽयमसुरोऽल्पका तत्सुतं पायुप्सृतं भक्तं ते भक्तवत्सला इन्द्रवाच प्रत्यानीता परं भवता त्रायता न स्वभागाः दैत्याक्रान्तं हृदयकमलं त्वद्गृहं प्रत्यबोधिकालग्रस्तं कियदमिमहो नाथ शुश्रूषतां ते मुक्तिस्तेषां न हि बहुमतां नारसिंहापरैः किं ऋषयावुचो त्वं नस्तपः परमं माथ यदात्मतेजो येनेदमादिपुरुषात्मगतं संसर्ज तद्विप्रलुप्तं मनुनाथशरण्यपालरक्षागृहीतवपुषा पुनरन्वंस्थाः पितरवुचुः श्राद्धानि नो अधिबुभुजे प्रसभं तनूजैर्दत्तानि तीर्थसमये अपपिबत्तिलाम्बो तस्योदरान् खविदीर्णवपादयार्चत् तस्मै नमो हरये अखिलधर्मगोप्त्रे सिद्धाऊचु यो नो गतिं योगसिद्धां साधुर्हारसीदयोगतपोबलेन नानादर्पं तं नखैर्निर्दधार तस्मै तुभ्यं प्रणतास्मोऽस्मि नृसिंहा विद्याधराऊचु विद्यां पृथक् धारणयानुराधां न्यसेदद्यो बलवीर्यदृप्ता सैन संख्ये पशुवदतस्तं माया नृसिंहं प्रणतास्म नित्यं नागाऊचु येन पापेन रत्नानि स्त्रीरत्नानि हृतानि न तद्वक्षापाटनेनासां दत्तानन्द नमोऽस्तु ते मनव ऊचुः मनवो वयं तौ निदेशकारिणोदिति जनेन देव परिभूतसेतवा भवता खलस्सा उपसंहृता प्रभो करवाम ते किमनुसाधिकिङ्करान् प्रजापतयौचुः प्रजेशा वयं ते परसाभिसृष्टा नयेन प्रजा वै सृजामो निषिद्धा सयेष त्वया भिन्नवक्षानुशेते जगन्मङ्गलं सत्त्वमूर्ते अवतारा गन्धर्वाऊचुः वयं विभूते नटनाट्यगायकायेनात्मसाद्वीरबलौजसा कृता स एष नीतो भवता दशामिमा किमुत्पतस्ता कुशलाय कल्पते चारणाऊचु हरे तवाघ्रिपङ्कजं भवापवर्गमाश्रिता यदेष साधुरक्षयस्त्वया समापितः यक्षाऊचुः वयं मनुचरमुख्या कर्मभिस्ते मनोगरिस्तैरदितिसुतेन प्रापिता वाहकत्वं स तु जनपरितापं तत्कृतं जानता ते नरहरुपनीता पञ्चतां पञ्चविंशा किं पुरुषाऊचु वयं किं पुरुषास्त्वं तु महापुरुष ईश्वरा अयं कुपुरुषो नष्टोऽधिकृता साधुभिर्यदा वैतालिकाऊचु सभासु सत्रेषु तवामलं यशो गीत्वा सपर्या महतीं लभामहे यस्तां वयनैसीदभ्रशमेष दुर्जनो दिष्ट्या हतस्थे भगवन् यथा मया किन्नराऊचु वयमीश किन्नरगणास्तमानुगादिति जेन विष्टिमनुनानुकारिता भवता हरे सव्रजनो अवसादितो नरसिंहनाथ विभवाय नो भव विष्णुपार्षदाऊचु अद्वैतद्नररूपमद्भुतं ते दृष्टं न शरणद सर्वलोकशरमा सोऽयं ते विधिकरीश विप्रसप्तस्
तस्येदं निधम् अनुग्रहाय विद्मः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां सप्तमस्कन्धे प्रह्लादनचरिते दैत्यराजवधे नृसिंहस्तवो नामाष्टमोऽध्यायः। बोले वृंदावन बिहारी लाल जी की जय। अथ नवमोऽध्यायः। नारद उवाच एवं सुरादयः सर्वे ब्रह्मरुद्रपुरःसरा नोपैतुं सकन्मन्युसरम्भं सुदुरासदं साक्षाक्षी प्रेषिता देवै दृष्ट्वा तन्महदद्भुतम् अदृष्टा श्रुतपूर्वत्वात् सा नोपेयाय शङ्किता प्रह्लादं प्रेषयामास ब्रह्मावस्थितमन्तिके तात्र प्रसमयोपेहि स्वपित्रे कुपितं प्रभुं तथेति शनकैराजन् महाभागवतोर्भकः उपेत भुवि कायेन ननामो वृधिताञ्जलिः स्वपादमूले पतितं तमर्भकं विलोक्य देवः कृपया परिप्लुतः उत्थाप तत्क्षीण दधात्कराम्बुजं कालाहि वितस्त्रधियां कृता भयं सतत्करस्पर्शधुताखिलाशुभा सपद्यविभक्तपरात्मदर्शनः तत्पादपद्यं हृदिनिर्वधो ददौ ह्रसत्तनुः क्लिन्नहृदश्रुलोचनः अस्तौषीद्धरिमेकाग्रमनसा सुसामाहिता प्रेमगद्दया वाचा तन्यस्तहृदयेक्षणा प्रह्लादुवाच ब्रह्मादयासुरगणा मुनयोऽथ सिद्धा सत्त्वैकतानमतयो वचसां प्रवाहै नाराद्युतं पुरुगुणैरधुनापि पिप्रुः किं त्रोष्टुमर्हति समेहरिरुग्रजाते मन्ये धनाभिजनरूपतपैश्रुतौजस्तेजा प्रभावबलपौरुषबुद्धियोगा नाराधना हि भवन्ति परस्य पुंसो भक्ता तुतोष भगवान् गजयूथपाय विप्राय द्विषड्गुणयुतादरविन्दनाभपादारविन्दं बिन्दं विमुखाक्षपचं वरिष्ठम् मन्येतदर्पितमनोर्वचनेर्हितार्थप्राणं पुनाति सकुलं नत भूरिमानः नैवात्मनः प्रभुरयं निज लाभपूर्णो मानं जनात् विदुषा करुणो गृणीते यद् यज्जनो भगवते विदधीतमानं तच्चात्मने प्रतिमुखस्य यथा मुखश्रीः तस्माद्गहं विगतविक्लईश्वरस्य सर्वात्मना महि गृणां यथा मनीषं नीचो जया गुणविसर्गमनुप्रविष्टा पूयेतेन पुमाननुवर्णितेन सर्वेऽहमे विधिकरास्तव सत्त्वधाम्नो ब्रह्मादयो वयमिवेशिनश्चोद्विजन्ता क्षेमाय भूताय हुतात्मसुखाय चास ब्रिकीडितं भगवतो रुचिरावतारैतदयच्च मन्युन्मसुरस्य हतस्त्वयाद्यामोदेत साधुरपवृश्चिकसर्पहत्या लोकास निर्वित्तमिताः प्रतयन्ति सर्वे नृपं नृसिंहविभयाय जनाः स्मरन्ति नायं विभेव्यजितते अतिभयानकास्य जीवार्कनेत्रभ्रगुटीरभसोऽग्रदंष्टात् आनस्त्रजाश्छत्रजकेसरशङ्कुकर्णान्निह्लादभीत् दिग्भादरिभिन्नखानात् त्रस्तोऽस्महं कृपणवत्सलदोषोऽग्रसंसारचक्रकदनाद्ग्रसतां प्रणीता बद्धासु कर्मभिरुषसत्तमाते ग्रीमूलं प्रीतोपवर्गशरणं यवसे कदानुः यस्मात् प्रिया प्रियवियोगसंयोगजन्मशोकाग्निना सकलयोनिषु दह्यमानं दुःखौ सदं तदपि दुःखमतद्वियाहं भूमन् भ्रमामि वद मे तव दास्ययोगं सोऽहं प्रियस्य सुहृदा परदेवताया लीलाकथास्तव निःसिंहविरिञ्च गीताञ्जस्थितर्मनुगुण
तर्म्यनुगृणन् गुणविप्रमुक्तो दुर्गाणिते पदयुगा लयहंससङ्गः बालस्य नेहं शरणं पितरौ नृसिंहनार्तस्य चागदम् उदन्वन्ति मञ्जतौ नौ तप्तस्य तत्प्रतिविधर्यैहाञ्जश्रेष्ठस्तावद्विभो तन्व्रतां त्वदुपेक्षितानां यस्मिन्यतो व्यर्हिषे येन च यस्य यस्माद् यस्मै यथा यदुतयस्त्वपरापरो वा भावा करोति विकरोति पृथक् स्वभावा संशोधितस्तखिलं भवता स्वरूपं माया मनः सृजति कर्ममयं बलीयः कालेन चोदितगुणानुमतेन पुंसा छन्दोमयं यद्जयार्पितषोडशारं संसारचक्रमजकोऽतितरेत् स्वत्वदन्यः स त्वं हि नित्यविजितात्मगुणः स्वधाम्ना कालो वशीकृतविसृज्य विसर्गशक्तिः चक्रे वृष्टिष्टमजयेश्वर षोडशारे निष्पीड्यमानमुपकर्ष विभो प्रपन्नं दृष्टा मयादिभिः विभो अखिल धृष्णपानामायुश्रियो विभविष्यति आञ्जनोऽयं ये यस्मत्पितुः कुपितहास विजृम्भितभू विस्फुर्जितेन लुलिता सा तु ते निरस्ता तस्मादमुस्तनुभृताम् अहमाशिषोऽज्ञा आयुः श्रियं विभो महेन्द्रियमां विरिञ्चा नेक्ष्यामि ते विललिताननुरुविक्रमेण कालात्मनोपनय मां निजभृत्य पार्श्वं कुत्रासि सा श्रुतिसुखा मृगतृष्णरूपा क्लेदं कलेवरं शेषरुजां विरोहा निर्विद्यते न तु जनो यदपीतविद्वान् कामानलं मधुलवैषय समयन्दुरापै क्वाहं व्रजप्रभो ईशतमोऽधिकेऽस्मिन् जाता सुरेतरकुले कृतवानुकम्पा न ब्रह्मणो न तु भवस्य न वै रमाया यन्मेऽर्पिता शिरसि पद्मकरं प्रसादः नैषा परापरमतिर्भवतो ननु स्याज्जन्तुर्यथात्मश्रुतो जगस्तथापि संसेवयासुरतरोरियुते प्रसादः सेवानुरूपमुदयो न परावरत्वम् एवं जनं निपतितं प्रभवाहि कूपे कामाभिकामं मनुयः प्रपतन् प्रसङ्गात् कृत्वात्मसात् सुरर्षिणा भगवन् गृहीता सोऽयं कथं न विशेषेत हृत्सेवां मत्प्राणरक्षणमनन्तपितुर्वधस्य मन्ये स्वभृत्यऋषिवाक्मृतं विधातुं खण्यं प्रगृह्यं यदवोचदसद्विदित्सु त्वामीश्वरो मदपरोऽवतु कं हरामि एकस्त्वमेव जगदेदमुष्य यत्त्वं मादन्तयो पृथगवस्यपि मध्यतस्य सृष्ट्वा गुणव्यतिकरं निजमायेदं नान्येव तैरेव सिद्ध तदनुप्रविष्टा त्वं वा इदं सदसदि सम्भवांस्ततोऽन्यो माया यदात्मपरबुद्धिरियं ह्यपार्था यदयस्य जन्मनिधनं स्थितिरीक्षणं च तद्वै तदेव वसुकालवदिष्टतर्वोऽन्यस्येदमात्मनि जगद्विलयाम्बुमध्ये शेषेत्मना निजसुखानुभवो निरीहा योगेन मीलितहृदयात्मनिपीन्द्रिय तुर्ये स्थितो न तु तमो न गुणासंयुञ्चे तस्यैव ते वपुरिदं निजकालशक्त्या संशोधितप्रकृतिधर्मण आत्मगूढम् अम्भस्तन्नन्तशयनादिभिरं मत्समाधे नार्भेर्भूतस्वकणिकावटवन्महाब्जं तत्सम्भवः कविरतो वन्यदपश्यमानस्त्वाबीजमात्मनि ततं स्वभरिविचिन्त्य नाविन्ददब्धशतमप्सु निमज्यमानो जात्यङ्कुरे कथमुहोपलभेत बीजं सा त्वात्मयोनिरतविस्मितासितोऽब्जं कालेन तीव्रतपसा परिशुद्धभावः
त्वामात्मनि सम्भुवि गन्धमिवाति सूक्ष्मं भूतेन्द्रियाशयमये विततं ददर्श एवं सहस्रवदनाङ्घ्रिशिरा करोरुनाशयास्य करणनयनाभरणायुधाढ्यं मायामहं लक्षितसन्निवेशं दृष्ट्वा महापुरुषमापमुदं विरिञ्चा तस्मै भवाहन्यशिरस्तनुवं च बिभ्रत वेदद्रुहावति बलो मधुकैटभाख्यो भक्त्वान् यच्छ्रुतिगणान् पूर्वजस्तमश्च सत्त्वं तौ प्रियतमां तनुमामनन्ति इत्थं रतिर्यगृषिदेघसावतारे लोकान् विवायसि हंसि जगत्प्रतीपान् धर्मं महापुरुषपाशियुगान् वृत्तं छन्नः कलौ यदभव स्त्रीयुगोत्सत्वम् नयतन्मनस्तव कथासु विकुण्ठनाथ सम्प्रीयते दुरितदुष्टं साधु तीव्रं कामातुरं हर्षशोकभयैर्षणातं तस्मिन् कथं तव गतिं विस्मृशामि दीना जीवैकतोऽच्युत विकर्षति मावृतप्ता शिष्णोऽन्यस्तद् तत्त्वगुदरं श्रवणकुतश्चित्रघाणोऽन्यत्तश्चपलस्त्रिक्वचस्कर्मशक्तिर्बहवः सपत्नैव गेहपतिं लुनन्ति एवं स्वकर्मपतितं भवेततरणया मन्योऽन्यजन्मरणासनभीतभीतम् पश्यञ्जनं स्वपरविग्रह वैरमैत्रं हन्तेति पारचरपि प्रहिमूढमध्य को त्वन्नत्र के अखिलगुरो भगवन् प्रयासा उत्तारणे यशभवसम्भवलोपहेतो मूढेषु वै मदनुग्रहार्थबन्धो किं तेन ते प्रियजनानुसेवतां नैवोद्विषे परदुरत्यवैतरण्यास् त्वद्गीर्यगाहन् महतां व्रतमग्नचित्तः सोचेततो विमुखचेतसेन्द्रियार्थं मायासुखाय परमुद्भतो विमूढान् प्रायेण देवमुनयासो विमुक्तकामा मौनं चरन्ति विजनेन परार्थनिष्ठा नैतान् विहाय कृपणान् विमुक्षे को नान्यं त्वदस्य शरणं भ्रमतोऽनुपश्येयन्मैथुनादिग्रामेदि सुखं विदुक्षं कण्डूयनेन करयोरिवधुकदुःखं तृप्यन्ति नेह कृपणः बहुदुःखभाजः कण्डूतिवन्मनसिजं विसहेति धीरः मौनव्रतश्रुततपोऽध्ययनस्वधर्मव्याख्यारहो जप समाधयापवर्ग्या प्रायः परं पुरुषं त्वजितेन्द्रियाणां वार्त्या भवन्त्युत नवात्र दाम्भिकानां रूपम् इमे सदसतीतो वेदसृष्टे बीजाङ्कुराव्युन चान्यदरूपकस्य युक्ता समक्षय भुव यत्र विचिन्वते त्वां योगेन वाणीमिव दारुषु नान्यतस्या त्वं वायुरग्निरवनिर्वियद्वम्बुमात्रा प्राणेन्द्रियाणि हृदयं चिदनुग्रहस्य सर्वं त्वमेव सगुणो विगुणस्य भूमन् नान्यत्स्त्वदस्त्यपि मनोवचसा निरुक्तं नैते गुणान् गुणिनो महदादयो ये सर्वे मनप्रभृत्या सह देववर्त्मा आद्यन्तमन्दुरगाय विदन्ति त्वामेवं विमृश्य सुधयो विरमन्ति शब्दात् तत् ते हर्तं नमस्तुति कर्मपूजा कर्मस्मृतिशरणयो श्रवणं कथायां संसेवया त्वयि विनीति षडङ्गया किं भक्तिजनः परमहंसगतौ लभेत नारदुवाच एतावद्वर्णितं गुणो भक्त्या भक्तेन निर्गुणः प्रह्लादं प्रणीतं प्रीतो यतमन्युरभाषत श्रीभगवानुवाच
प्रह्लाद भद्रभद्रं ते प्रीतोऽहं ते असुरोत्तमा वरं वृषीवृणीष्वाभिमतं कामपूरोऽस्म्यहं नृणां माम प्रीणतयायुष्मन् दर्शनं दुर्लभं हि मे दृष्ट्वा मां न पुनर्जन्तुरात्मानं तप्तुमर्हति प्रीणन्ति हतमां धीरा सर्वभावेन साधवा श्रेयस्कामा महाभागा सर्व्यासामासि साम्प्रतिम् एवं प्रलोभ्यमानोऽपि वरलोकप्रलोभनैकान्तित्वाद् भगवति तैक्षतनानुसुरोत्तमः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां सप्तमस्कन्धे प्रह्लादचरिते भगवतस्तवो नाम नवमो अध्यायः। बोलिए वृंदावन बिहारी लाल जी की जय। अथ दशमो अध्यायः। नारद उवाच भक्तियोगस्य तत्सर्वं मन्त्रायतयार्भकः मन्यमानो ऋषिकेशं विस्मयमान उवाच। प्रह्लाद उवाच मां प्रलोभयोत्पत्त्यासक्तं कामेषु तैर्वरैः तत्सङ्गभीतो निर्विणाममुचुस्त्वामुपाश्रितः भृत्यलक्षणजिगासुर्भक्तं कामेषु चोदयत् भवान् संसारबीजेषु हृदये ग्रन्थिषि प्रभो नान्यथात्यखिलगुरो घटेत करुणात्मना यस्य आशीष आशास्तेन स भृत्त स वै वणिक आशासानो न वै भृत्तः स्वामिन्याशिष आत्मना न स्वामी भृत्यता स्वामनिक्षन् यो राति चाशिषः अहं त्वकामस्त्वद्भक्तस्त्वं च स्वाम्यन्यपाश्रया नान्यथेहावयोरर्थो राजसेवकयोरिव यदराशीष मे कामान् वरांस्त वरदर्शव कामानां हृदसन्नोऽहं भवतस्तु व्रणेमरम् इंद्रियाणि मनः प्राणात्मा धर्मो धृतिर्मति रे श्रीस्तेजः स्मृति सत्यं यस्य नश्यन्ति जन्मना विमुच्यन्ति यदा कामान् मानवो मनसि स्थितान् तर्हेव पुण्डरीकाक्ष भगवद्वत्त्वाय कल्पते। नमो भगवते तुभ्यं पुरुषाय महात्मने हरे अद्भुतसिंहाय ब्रह्मणे परमात्मने। नृसिंहोवाच नैकान्तितो मे मयि जाहित्वाहाशिष आशासते अमुत्रं जये भगवद्विदा अथापि मन्वन्तरमेतदत्र दैत्येश्वराणामनुभुङ्क्ष भोगान् कथामदीयाजुषमाणाः प्रियास्त्वं मावेश मामात्मनि सत्यमेकम् सर्वेषु भूतेष्वधियज्ञमीशं यजस्व योगेन च कर्म हिन्वन् भोगेन पुण्यं कुशलेन पापं कलेवरं कालजमेन हित्वा कीर्तिं विशुद्धां सुरलोकगीतां विताय मामेष मुक्तबन्धा यः एतत् कीर्तयन् मह्यं त्वया गीतमिदं नरास्त्वां च मां च स्मरन् काले कर्मबन्धात् प्रमुच्यते। प्रह्लाद उवाच वरं वरय एतत् मे वरदेशान् महेश्वरा यदनिन्दते पिता मे त्वां विद्वांस्तेजयेश्वरम् विद्वामरसाशयः साक्षात् सर्वलोकगुरं प्रभुं प्रार्थयेति मृषादृष्टिस्त्वद्भक्ते मयि साघवान् तस्मात् पिता मे पूये दुरन्ताद् दुस्तरादघात् भूतस्ते अपाङ्गसन्दृष्टदा कृपणवत्सला। श्रीभगवानुवाच त्रिसप्तभिः पिता पूता पितृभिः सह ते अनघ यत्साधो वस्त्रगृहे जातो भवान् वैव कुलपावना यत्र यत्र च मद्भक्ताः प्रशान्ताः समदर्शिनः साधवाः समुदाचारास्ते पूयन्त्यपि कीकटाः
सर्वात्मना न हिंसन्ति भूतग्रामेषु किञ्चन उक्षावचेषु तेन्द्रेन्द्रमद्भावेन गतस्पृहा भवन्ति पुरुषा लोके मद्भक्तास्त्वमानुव्रताः भवान् मे खलु भक्तानां सर्वेषां प्रतिरूपधृक् कुरु त्वं प्रेतकार्याणि पृथुभूतस्य सर्वशः मदङ्गस्पर्शनेनाङ्गलोकान् यास्यति सुप्रजाः पितरं चास्थानमातिष्ठ यथोक्तं ब्रह्मवादिभिः मय्यावेशमनस्तात् कुरु कर्माणि मत्परः नारदुवाच प्रह्लादोऽपि तथा चक्रे पितुर्यत्साम्प्रदायिकं यथाहं भगवान् राजन्नभिषिक्तो द्विजोत्तमैः प्रह्लादसमुखं दृष्ट्वा ब्रह्मा नरहरिं हरिं स्तुत्वा वाग्भिः पवित्राभिः प्राहर्देवादिभिर्वृता ब्रह्मोवाच देवदेवाखिलाध्यक्ष भूतभावान् पूर्वज दिष्ट्या ते निहितः पापो लोकसन्तापनो सुरा योऽसो लब्धवरो मत्तौ न बध्यो मम सृष्टिभिः तपो योग्यबलो नद्यासमस्तनी निगमानन् दिष्ट्या सस्य तनया साधुर्महाभागवतोर्भका त्वया विमोचितो मृत्युर्दिष्ट्या त्वां समितोऽधुना एतद्वपुस्ते भगवन् ध्यायतः प्रयतात्मना सर्वतो गोप्तृसन्त्रासान्निवृतोरपि जिघांसतः नृसिंहोवाच मयिवं वरो वसुराणां ते प्रदेयः पद्मसम्भवा वरः क्रूरनिसर्गाणां महीनाममृतं यथा नारदुवाच इति युक्ता भगवान् राजस्तैत्रैवान्तर्धरे हरि अदृश्या सर्वभूतानां पूजिता परमेष्ठिना ततः सम्पूज्य शिरसा वन्दे परमेष्ठिनं भौं प्रजापतिं देवान् प्रह्लादो भगवत्कलाः तद्काव्याद्विशारदमुनिभिः कमलासनः दैत्यानां दानवानां च प्रह्लादमकरोत्पत्तिं प्रतिनन्त ततो देवा प्रयुज्य परमाशिषा स्वधामानि ययो राजन् ब्रह्माद्या प्रतिपूजिता एवं तौ पार्षदो विष्णोर्पुत्रत्वं प्रापितौ उदितेः हृदि स्थितेन हरिणाभैर्भावेन तौ हतौ पुनश्च विप्रशापेन राक्षसौ तौ बभूवतौ कुम्भकर्णदशग्रीवौ हतौ तौ रामविक्रमैः शयानो युधिनि बृहद्हृदयो रामसायकैः तक्षितौ जहतुर्देहं यथा प्राक्तन जन्मनि ताविहाद्य पुनर्जातौ शिशुपालकरुषजौ हरौ वैरानुबन्धेन पश्यस्तस्ते समीयतु येनः पूर्वकृतं यद् तद् राजाना कृष्णवैरिणा जौस्त्वन्ते तदात्मानं कीटापेशस्कृतो यथा भगवतो भक्त्या परं याविदा नृपश्चैदादया सात्म्यं हरेस्तश्चिन्तया ययो आख्यातं सर्वमेतत्ते यन्मा त्वं परिपृष्टवान् दमघोषं सुतादीनां हरे सात्म्यविदुषाम् एषा ब्रह्माण्डदेवस्य कृष्णस्य च महात्मना अवतारकथा पुण्या वधो यत्रादि दैत्ययो प्रह्लादस्यानुचरितं महाभागवतस्य च भक्तिर्ज्ञानं विरक्तिश्च यथात्मं चास्य वै हरे सर्गे स्थित्यपि यशस्य गुणकर्मानुवर्णनं परावरेषां स्थानां कालेन व्यतयो महान् धर्मो भागवतानां च भगवानेन गम्यते आख्यानेन अस्मिन् समाम्नातम् आध्यात्मिकं शेषतः एतत् पुण्यमाख्यानं विष्णोर्वीरोपगृहीतं कीर्तये श्रद्धया श्रुत्वा कर्मपाशैर्विमुच्यते एतदयादिपुरुषस्य महेन्द्रलीलां दत्तेन्द्रयूतपवदं प्रयता प्रठेत दैत्यात्मजस्य च शतां प्रवरस्य पुण्यं श्रुत्वानुभाव कुतो भयमेति लोकं योऽयं न लोके बत भूरिभागा लोकं पुनान मुनयो भियन्ति येषां ग्रहाणावसतीति साक्षात् गूढं परं ब्रह्म मनुष्यलिङ्गं सवाद्यं ब्रह्म महद्विमृग्य
कैवल्यनिर्वाणसुखानुभूतिप्रिया सुहृद्वा खलु मातुलेय आत्महरणीयो विधिकृत्य गुरुश्च न यस्य साक्षात् भवपद्यदादिभिः रूपं धिया वस्तु योपवर्णितं मौनो न भक्तोपशमेन पूजिता प्रसीदितामेष सान्त्वतां पतिं स एष भगवान् राजन्वियतनोदवियतं यशा पुरा रुद्रस्य देवस्य मयेनानन्तमायिना राजोवाच कस्मिन् कर्मणि देवस्य मयोऽह अन्यगदीसुतो यथा चोपचिता कीर्ति कृष्णेनानेन कथ्यतां नारदुवाच निर्जितासुरा देवैर्युद्धेनोपवृण्यते मायिनां परमाचार्यं मयं शरणं माययुः स निर्माय पुरस्त्रिस्रो हेमिरोपाप्यशिर्विभो दुर्लक्ष्यापाय संयोगाः दुर्विक्त्यर्थपरीक्षिताः ताभिस्ते असुरसेनान्यो लोकांस्त्रीनसेश्वरान् नृप ईश्वरन्तो नाशयाञ्चक्रुः पूर्ववैरमलक्षिता ततस्ते सेश्वरा लोका उपासादेश्वर विभो त्राहिनस्तावकान् देवो विनष्टान् त्रिपुरालयैः अथानुग्रह भगवन्नात्मा भष्टे भयष्टेति सुरान् विभो शरं धनुषि सन्धाय पुरे स्रस्तं वयं युजत ततो अग्निवर्णायशव उत्पेतुः सूर्यमण्डलात् यथा मयूखसन्दोहा नादृश्यन्त पुरो यथा तैः स्पृष्ट्वा विशवः सर्वे निपेतु स्म पुरौकसा तानानीय महायोगी मया कूपरसे क्षिपत् सिद्धामृतरसः स्पृष्ट्वा वज्रसारा महोजसा उत्तस्थुर्मे गदलना वैद्युताय वहेनया विलोकभग्नसङ्कल्पं विमनस्कं रसध्वजं तदायं भगवान् विष्णुर्तत्रोपायं कल्पयत् वस्य आसीदतः ब्रह्मा स्वयं विष्णुरयं हि गौः प्रविश्य त्रिपुरं काले रसकूपामृतं पपौ ते सुराय विपश्यन्तो न्यसेधन् विमोहिताः तद्विज्ञाय महायोगी रसपालानिदं जगौ स्वयं विशोकाशोकार्तं निस्मरदैव गतिं च तां देवोऽसुरो नरोभ्यो वा नेश्वरोऽस्तिह कश्चन आत्मनोऽन्यस्य वा दुष्टं दैवेनापोहितं दयौ अथासौ शक्तिभिः स्वाभिः शम्भो प्राधानिकं व्यधात् धर्मज्ञानविरक्तिर्रिद्धि विद्या क्रियादिभिरथं सूतं ध्वजं वाहन् धनुर्वर्मसरादियत् सन्नद्धो रथमास्थाय शरं धनुरुपाददे शरं धनुषि सन्धाय मुहूर्ते अभिजितीश्वरः तदा हतेन दुर्भेदाहरोऽथ त्रिपुरो नृपः दिवि दुन्दुभयो ने दुर्विमान शतशङ्कुलाः देवर्षि पितृसिद्धेशा जयति कुसुमोत्करैः अवाकिरञ्जगृहृष्टा नृतश्चाप्सरो गणाः एवं दग्ध्वा पुरस्त्रिस्रो भगवान् पुरः नृप ब्रह्मादिभिः स्तूयमानं स्वधामं प्रत्यपद्यत एवं विधान्यसि हरिः स्वमाया विडम्बमानस्य नृलोकमात्मना वीर्याणि गीत्यान् ऋषभिर्जगद्गुरुर्लोकान् पुनानान्यपरं वदामि किम् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां सप्तमस्कन्धे युधिष्ठिरनारदसंवादे त्रिपुरविजयो नाम 10मोऽध्यायः। बोलिए वृंदावन बिहारी लाल जी की जय, उमापति महादेव जी की जय, सियावर रामचंद्र जी की जय, पवन सुत हनुमान की जय।